वशीकृतेन मनसा तन्निर्गुणं निष्क्रियं ज्योति किंचन योगिनो यदि परं पश्यन्ति पश्यन्तु ते। अस्माकं तु तदेव लोचन चमत्काराय भूयाच्चिरम् कालिन्दी पुलनेषु यत्किमपि तन्नीलं महो धावति। मन्नाथः श्रीजगन्नाथः मद्गुरु श्रीजगद्गुरुः मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। अस्माकं महत् सौभाग्यं वर्तते यत् बद्रिकाश्रमे भगवतः बद्रीनाथस्य चरणयोः सन्निधौ च उत्तम संस्थानद्वारा अस्यां विद्वत्सभा चतुर्थ्याम् अद्य तृतीय दिवसे पंचम सत्रे गुरु कृपया वयं समवेतास्मः। इदानीं संपूज्यानां गुरुचरणानां भवतां समेषां पौनः पुण्येन स्वागतम् अभिनन्दनं च। इदानीं सभायाः प्राक् एका विशिष्टा परंपरा मंगलस्य, अतः विघ्नध्वंस निवारणाय इदानीं वैदिक मंगलाचरण करणाय राम प्रसाद महोदयम् इदानीम् आह्वयामि। हरिः ॐ विष्णोः कर्माणि पश्याता जातो परातानि पस्पासे इंदरसिया जुजियाः शाखा कस्तवाज्जूनक्ति सतवाज्जूनक्ति कसमैत्तवाज्जूनक्ति तस्मैत्तवाज्जूनक्ति कर्मणे वां बेखाय वां हरिः ॐ। वैदिक मंगलाचरणानन्तरं पौराणिक मंगलाचरण करणाय इदानीम् अस्माकं ज्येष्ठः श्रेष्ठः श्री संदीप महोदयाः अत्र विराजन्ते, तान् प्रार्थयामि। ज्येष्ठाः श्रेष्ठाः या कुन्देन्दुतुषारहार धवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युत शङ्कर प्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। इदानीं मंगलाचरणानन्तरम् अस्य कार्यक्रमे
इदानीम् अर्थवद्धातुरप्रत्ययः प्रातिपदिकम् इति सूत्रमवलम्ब्य ये प्रतिभागिनः सन्ति ते अत्र आगत्य स्वीयं विषयम् उपस्थापयन्तु। भवता प्रतिपादितम् अर्थवद् धातुरप्रत्ययः प्रातिपदिकम् इत्यत्र अर्थवत् पदाभावे धनं वनं प्रतिवर्णम् इत्यत्र प्रतिवर्णं संज्ञा न भविष्यति। कुतः अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम् इति परिभाषा बलात् इति अनेन उक्तम्। तथा च सूत्रस्य अर्थापि विहितः धातुनिष्ठ प्रतियोगितानुरूपित प्रत्ययनिष्ठ प्रतियोगितानुरूपित प्रत्यांतदादिनिष्ठ प्रतियोगितानुरूपित भेदत्वावच्छिन्न विशेषता तादृश विशेषता समानाधिकरण स्वरूप संबंधावच्छिन्न भेदत्वावच्छिन्न भेदनिष्ठ प्रकारतानुरूपित आश्रयत्वावच्छिन्न आश्रयनिष्ठा विशेषता तादृश विशेषता समानाधिकरण अभेद संबंधावच्छिन्न आश्रयत्वावच्छिन्न आश्रयनिष्ठ प्रकारतानुरूपित अर्थवत्वावच्छिन्न अर्थवनिष्ठा विशेषता तादृश विशेषता समानाधिकरण अभेद संबंधावच्छिन्न अर्थवत्वावच्छिन्न अर्थवनिष्ठ प्रकारतानुरूपित शब्द स्वरूपत्वावच्छिन्न शब्द स्वरूपनिष्ठा विशेषता तादृश विशेषता समानाधिकरण स्वानिष्ठोद्देश्यता निरूपित विधेयता भक्त संबंधावच्छिन्न शब्द स्वरूपत्वावच्छिन्न शब्द स्वरूपनिष्ठ प्रकारता निरूपित प्रातिपदिकत्वावच्छिन्न प्रातिपदिकनिष्ठा विशेषता तादृश विशेषता समानाधिकरण अभेद संबंधावच्छिन्न प्रातिपदिकत्वावच्छिन्न प्रातिपदिकनिष्ठ प्रकारता निरूपित संज्ञात्वावच्छिन्न संज्ञानिष्ठा विशेषता तादृश विशेषता समानाधिकरण अभेद संबंधावच्छिन्न संज्ञात्वावच्छिन्न संज्ञानिष्ठ प्रकारतानुरूपित तिङर्थ कर्तृत्वावच्छिन्न तिङर्थ कर्तृनिष्ठा विशेषता तादृश विशेषता समानाधिकरण वृत्तत्व संबंधावच्छिन्न तिङर्थ कर्तृत्वावच्छिन्न तिङर्थ कर्तृनिष्ठ प्रकारतानुरूपित सत्तात्वावच्छिन्न सत्तानिष्ठा विशेषता अस्य सूत्रस्य साभूतो जायते। तथा च अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम् इति परिभाषा बलात् धनं वनं प्रतिवर्ण संज्ञा न भविष्यति इति अनेन उक्तम्। अय भो भवान् न जानाति इयं परिभाषा कुत्र प्रवर्तते विशिष्ट रूपोपादाने इयं परिभाषा प्रवर्तते विशिष्ट रूपोपादानत्वं च आनुपूर्ववच्छिन्न विषयता प्रयोजकत्वं विशिष्ट रूपोपादानत्वम्। अतः अर्थवद धातुर प्रत्ययः प्रातिपदिकं सूत्रं किं ब्रूते धातुभिन्नम् अर्थवत् स्वरूपम् एवञ्च प्रत्ययभिन्नं यद् अर्थवत् स्वरूपं वर्तते एवञ्च प्रत्यांतदादिभिन्नं यद् अर्थवत् स्वरूपं वर्तते तस्य किं रूपं न ज्ञायते घटो वा पटो वा मठो वा यः कश्चन अपि शब्दाः स्यात् तस्य सर्वस्य प्रातिपदिक संज्ञा स्यात् तस्य सर्वस्य प्रातिपदिक संज्ञा स्यात्। अतः तत्र नास्ति अतिव्याप्ति अतः अस्मिन् सूत्रे अर्थवत् ग्रहणम् आवश्यकम्। अनुपूर्व्यावच्छिन्न साक्षात् विशिष्टता प्रयोजकत्वं यत्र अस्ति तत्रैव विशिष्ट रूपोपादाने परिभाषा प्रवर्तते। अत्र धातुभिन्नं किमस्ति धातुभिन्नम् अर्थवत् स्वरूपं प्रत्ययभिन्नं यद् अर्थवत् स्वरूपं वर्तते अतः प्रत्यांतदादिभिन्नं यद् अर्थवत् स्वरूपं वर्तते तस्य किं रूपं न ज्ञायते घटो वा पटो वा मठो वा यः कश्चन अपि शब्दः स्यात् तस्य सर्वस्य प्रातिपदिक संज्ञा भवति। परिभाषा कुत्र प्रवर्तते विशिष्ट रूपोपादाने इदानीं श्री गुरुचरणकमलेभ्यो नमः। इदानीम् अर्थवत् धातुर प्रत्ययः प्रातिपदिकम् इत्यस्मिन् सूत्रे अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम् इति परिभाषया कार्यं न चलिष्यति इति अनेन महोदयेन प्रतिपादितम्। तथा च सूत्रार्थोऽपि विहितः धातुत्वावच्छिन्न प्रत्ययत्वावच्छिन्न प्रत्ययान्तदादित्वावच्छिन्न प्रकारतानिरूपित भेदत्वावच्छिन्न भेदनिष्ठा विशेषता तद्विशेषता समानाधिकरण
स्वरूप संबंधावच्छिन्न भेदत्वावच्छिन्न भेदत्वावच्छिन्न आश्रयत्वावच्छिन्ना विशेषता तादृश विशेषता समानादि भेदनिष्ठा प्रकारता निरूपित आश्रयत्वावच्छिन्ना विशेषता तादृश विशेषता समानाधिकरण अभेद संबंधावच्छिन्न आश्रयत्वावच्छिन्न आश्रयनिष्ठ प्रकारता निरूपित अर्थत्वावच्छिन्ना विशेषता तद विशेषता समानाधिकरण अभेद संबंधावच्छिन्न अर्थवत्वावच्छिन्न अर्थवनिष्ठ प्रकारता निरूपित सप्त स्वरूपत्वावच्छिन्ना विशेषता तादृश विशेषता समानाधिकरण स्वनिष्ठोद्देशता निरूपित विधेयतावत्व संबंधावच्छिन्न सप्त स्वरूपत्वावच्छिन्न सप्त स्वरूपनिष्ठ प्रकारता निरूपित अर्थवत्व प्रातिपदिकत्वावच्छिन्ना विशेषता तद विशेषता समानाधिकरण अभेद संबंधावच्छिन्न प्रातिपदिकत्वावच्छिन्न प्रातिपदिकनिष्ठ प्रकारता निरूपित संज्ञात्वावच्छिन्ना विशेषता तादृश विशेषता समानाधिकरण अभेद संबंधावच्छिन्न संज्ञात्वावच्छिन्न संज्ञानिष्ठ प्रकारता निरूपित तिंगर्थकर्तृत्वावच्छिन्ना विशेषता तादृश विशेषता समानाधिकरण वृत्तित्व संबंधावच्छिन्न तिंगर्थकर्तृत्वावच्छिन्न तिंगर्थकर्तृनिष्ठ प्रकारता निरूपित असधात्वर्थ सत्तात्वावच्छिन्ना सत्तानिष्ठा विशेषता अयं सावधबोधः प्रस्तुतः तथा च अर्थवत् ग्रहणं किमर्थं तर्हि धनं वनं प्रतिवर्णं संज्ञामाभूत् इदानीं तथा सति अत्र अधा सूत्रे अधातुपदम् अत्र अधातुपदं धातु अवयवे लाक्षणिकं तथा सति तथा भविष्यति धात्ववयवभिन्नस्य प्रातिपदिक संज्ञा अयं धन शब्दः धात्ववयवः धातुतः निष्पन्नः धात्ववयवः अतः इति कृत्वा अत्र अधातु इति निषेधेनैव अत्र प्रातिपदिक संज्ञा न भविष्यति पुनः अत्र अस्मिन् सूत्रे अर्थवद्धातुरप्रत्ययः प्रातिपदिकम् इत्यस्मिन् सूत्रे अर्थवद्ग्रहणं किमर्थम् एवञ्च तत्रैव विभक्तिर्भवति यत्र प्रातिपदिक संज्ञा भवति एवञ्च केनचित् उक्तम् आसीत् एकवचनम् उत्सर्गतः करिष्यति अयि भो इयमपि परिभाषा सर्वत्र न प्रवर्तते सति गमके एकवचनम् उत्सर्गतः करिष्यति यथा हुं फटादिभ्यः इत्यत्र एकवचनम् आयाति अव्ययगण पठित पाठ सामर्थ्यात् एकवचनम् आयाति अव्यादाप्सुपः अनेन लोपे कृते हुं फटादिभ्यः इति भवति परन्तु यदि अव्ययगणे पाठ एव नास्ति तर्हि अव्ययगणे पाठ एव नास्ति तर्हि विभक्त्युत्पत्तिर्न भविष्यति अव्यादाप्सुपः इति लोपं कथं कुर्यात् अव्ययादाप्सुपः इति सूत्रेण लुग् विधान सामर्थ्यात् न अव्ययगण पठितत्वात् इति भवति यदि मूलग्रन्थे तु तदेव अस्ति न अव्ययादाप्सुपः इति सूत्रं तत्र मानं तत्र विभक्त्युत्पत्तौ अतः तद् लुग् विधान सामर्थ्यात् इति वक्तव्यं परन्तु यदि अव्ययगणे पाठ एव नास्ति तर्हि कथम् अव्यादाप्सुपः लुक् कथं भविष्यति तन्न सूत्रे मूले किम् उक्तम् तत् सूत्रसामर्थ्यादेव पाठः सूत्रसामर्थ्यादेव अस्ति अव्ययग्रहणं प्रमाणं वा अव्ययादाप्सुपः इति लुग् विधानं प्रमाणम् इदानीं तु अव्यादाप्सुपः इति तन्न पृच्छामि भोः तद्विना तन्न सम्भवति इति इत्यादिकं मया न पृच्छ्यते सूत्रे तत्र किं लिखितमस्ति अव्ययादाप्सुपः इति अव्ययाद् विहितस्य सुपः लुग् विधान सामर्थ्यात् किं कल्प्यते अव्ययादिभ्यः स्वाद्युत्पत्तिः इति कल्प्यते अतः अव्ययादाप्सुपः इति सूत्रमेव तत्र प्रमाणं तदेव अस्ति अव्ययग्रहणसामर्थ्या इति वदति कारणमस्ति अव्ययग्रहणसामर्थ्यात् पाठः तत्र तदा तु अव्ययादाप्सुपः सामर्थ्यं कस्य कल्पनीयं किं वदामि किं विधानस्य किं लुग् विधानस्य किं तत्र लुग् विधानस्य एव अस्ति परन्तु किं वदामि यदा अव्ययगणे पाठ एव नास्ति तर्हि अव्यादाप्सुपः कथं भविष्यति अनेन सूत्रेण लुक् कथं भविष्यति इति वदामि अपि च अव्ययादाप्सुपः एव नास्ति इति न वदामि अव्ययगण पठितत्वेन तस्य किञ्चित् फलमस्ति पदत्वसिद्धिफलमस्ति पदत्वं कथं यदा सुविभक्तिः तदा न पदत्वं भवति किमुच्यते उच्चैस्ते सम्यक् उच्चारणम् इत्यादिषु स्थलेषु उच्चैस्तराम् इत्यादौ पदत्वसिद्धिः विना सुबुत्पत्तिमन्तरः कथं भवति यदि अव्ययगणे पाठ एव नास्ति तर्हि कथम् अव्यादाप्सुपः अनेन लोपः कथं कुर्यात् इदानीं तर्हि अव्यादाप्सुपः इदं सूत्रमेव मानमस्ति यत्र लुक् सामर्थ्यात् अत्र अर्थवत् ग्रहणस्य इदानीमपि
न इदानीम् अर्थे इदानीमपि अर्थग्रहणस्य न आवश्यकं तर्हि कुतः किं भवद्भिः कुतः इदानीं धनं वनम् इति व्यावर्त्यं प्रदर्शितम् आम् इदानीम् उच्यते विनिसत्ति गमके एव स्वाद्युत्पत्तिर्भवति अत्र गमकं नास्ति नास्ति। क्वचित् गमकं यत्र वर्तते तत्र भवतु तत्र नाम। भवति। धनं वनम् इत्यत्र एवं गमकं नास्ति अतः स्वाद्युत्पत्तिर्न भवति यत् फलं प्रदर्शितम् अर्थवत् ग्रहणस्य धनं वनं तत् न सम्भवति फलाभावात् विभक्त्युत्पत्तिः न भविष्यति। हा, अत्र दोषः नास्ति दोषः नास्ति। किञ्च प्रकारान्तरेण निषेधापि यत्र वर्तते घटककारः धातुवयव पर्यन्तं तेन लाक्षणिकम् तेन उभयं कथितम्। हा, इदानीम् अर्थवत् ग्रहणस्य किं प्रयोजनम् इति प्रयोजनम् भवतां इति मे प्रश्नः प्रश्नः। हा। श्रीमता अर्थवदधातुरप्रत्ययः प्रातिपदिकम् अस्मिन् सूत्रे अर्थवद् इति किं धनं वनं प्रतिवर्णं संज्ञामाभूत् इति आचार्येण भट्टोजीदीक्षितेन मनोरमायाम् अयं विषयः प्रतिपादितः अस्य विषयस्य मूलभूतं भाष्येऽपि अयं विषयः आगतः एवञ्च सूत्रस्य अर्थो भवता वीता धातुनिष्ठ प्रकारता निरूपित प्रत्ययनिष्ठ प्रकारता निरूपित प्रत्यांतदादनिष्ठ प्रकारता निरूपित वेदत्वावच्छिन्ना विशेषता तादृश विशेषता समानाधिकरण स्वरूप संबंधावच्छिन्न वेदत्वावच्छिन्न वेदनिष्ठ प्रकारता निरूपित आश्रयत्वावच्छिन्ना विशेषता तादृश विशेषता समानाधिकरण अवेद संबंधावच्छिन्न आश्रयत्वावच्छिन्न आश्रयनिष्ठ प्रकारता निरूपित अर्थवत्वावच्छिन्ना विशेषता तादृश विशेषता समानाधिकरण वेद संबंधावच्छिन्न अर्थवत्वावच्छिन्न अर्थवदनिष्ठ प्रकारता निरूपित शब्द स्वरूपत्वावच्छिन्ना विशेषता तादृश विशेषता समानाधिकरण स्वनिष्ठ उद्देश्यता निरूप विधेयतावत्व संबंधावच्छिन्न शब्द स्वरूपत्वावच्छिन्न शब्द स्वरूपनिष्ठ प्रकारता निरूपित प्रातिपदिकत्वावच्छिन्ना विशेषता तादृश विशेषता समानाधिकरण अवेद संबंधावच्छिन्न प्रातिपदिकत्वावच्छिन्न प्रातिपदिकनिष्ठ प्रकारता निरूपित संज्ञात्वावच्छिन्ना विशेषता तादृश विशिष्टता समानाधिकरण अभेद संबंधावच्छिन्न संज्ञात्वावच्छिन्न संज्ञानिष्ठ प्रकारता निरूपित तिङर्थ कर्तृत्वावच्छिन्ना विशेषता तादृश विशेषता समानाधिकरण प्रत्यक्ष संबंधावच्छिन्न तिङर्थ कर्तृत्वावच्छिन्न तिङर्थ कर्तृनिष्ठ प्रकारता निरूपित असधातृ सत्तात्वावच्छिन्ना विशेषता अयम् अर्थः प्रतिपादितः इदानीम् अर्थवद् ग्रहणाभावेपि अत्र अतिव्याप्ति दोषः नास्ति यतोहि प्रतिवर्णं संज्ञा न भविष्यति कथं न भविष्यति यतोहि न धातु अधातु धातुपदं धातुमपि ब्रूते अतः धनशब्दः वनशब्दः कस्माच्चित् धातुः निष्पन्नः इति इदानीं धातुवयवः वर्तते इति कृत्वा धातुवयवभिन्नस्य धातुभिन्नस्य प्राविसंज्ञा भवति अयञ्च धनघटका धकारा नकारश्च वनघटका वकारा नकारश्च धातुवयभूता धातुभिन्ना नास्ति इति कृत्वा धातु प्रयुदासेनैव धनं वनं प्रतिवर्णं संज्ञा न भविष्यति इति अनेन प्रतिपादितम् अत्र वनम् इत्यत्र का धनम् इत्यधिनोते हे धनम् वनम् इत्यत्र का धातु अभ्युत्पन्न प्रातिपदिकमिति तत्र भैरवी टीकायां लिखितमस्ति सम्भवतः वनम् इत्यत्र अभ्युत्पन्नत्वम् इति धिनोते धनम् इति तस्य व्युत्पत्तिः दर्शिता वनम् इत्यस्य वनम् इत्यत्र कश्चन दातुं शक्नोति इति रीत्या अग्रे उच्यते न तत् समानं द्वितीयं सति गमके एव तत् भवति यद्यपि यद्यपि धनं वनम् इत्यत्र नास्ति कश्चन दोषः तथापि दशदाडिमान् षड्कूपाः इत्यादि यः समुदायः वर्तते भाष्यकारेण उक्तः अस्य समुदायस्य यदि अस्मिन् सूत्रे अर्थबोधं नास्ति तर्हि अस्य समुदायस्य प्रातिपदिक संज्ञापत्ति कुतः अयञ्च दशदाडिमान् षड्कूपाः यः समुदायः वर्तते खलु स समुदायेन अर्थवान् वर्तते यतोहि परस्पर पदार्थानां यत्र अन्वयो भवति स समुदायः अर्थवान् भवति एतेषां पदानां यः अर्थः तेषाम् अर्थानां परस्पर अन्वयो न भवति इति कृत्वा अयं समुदायः अनर्थकः यदि अस्मिन् सूत्रे अर्थवदं न स्यात्
तर्हि किं स्यात् अस्माकम् अस्य अनर्थकस्य समुदायस्य प्रातिपदिकसंज्ञा पत्तिः अतः एतस्य दोषस्य परिहाराय अर्थपदं देयम् अर्थपदं व्यर्थं नास्ति अतः यदुक्तं भगवता पाणिनिना अर्थपदधातुरप्रत्ययः प्रातिपदिकं साधु एव उक्तम् इत्यत्र नास्ति कश्चन संशयः इति अत्र दशदाडिमानि षडपूपाः इति अर्थवत् इत्यस्य प्रत्युदाहरणम् उक्तं परन्तु तद् न सम्भवति कुतः यथा अर्थवद्धातुरप्रत्ययः इति सूत्रेण राजन् गश् पुरुसुसु इति समुदायस्य प्रातिपदिकसंज्ञा सिद्धा उत्तरसूत्रे च समासग्रहणं नियमार्थं सिद्धे सति आरभ्यमाणो विधिः नियमानि कल्पते तत्र तावत् किमर्थं राजनगश् पुरुषु इत्यस्य सिद्धा अस्ति यतोहि धातुभिन्नः प्रत्ययभिन्नः अयं वक्ष्यति अयं विषयः अयं वक्ष्यति श्रोतव्यम् अग्रे न तदानीं कर्तव्यम् अग्रे किं प्रतिवचनं ददाति तदानीं कथयत् आक्षेपति अवयवातिरिक्तः समुदायः तदा आक्षेपन्ते अभिन्नो वा इत्यर्थः तत्र नियमे एव सङ्कोचः अर्थवतामेव अयं नियमः अस्ति अतः अर्थवत्तमेव नास्ति। सर्वं श्रोतव्यं यदा नागच्छति चिन्ता नास्ति श्री गुरुचरण कमलेभ्यो सर्वं नमः वक्ष्यति भवता अर्थवदधातुरप्रत्ययः प्रातिपदिकं प्रत्ययाः प्रातिपदिकं प्रत्ययाः भवतु नाम किं सूत्रं पुनरेकवारम् अर्थवदधातुरप्रत्ययः प्रातिपदिकम् यदा यदा कश्चन शोधे तदा अधिकम् अन्यथा भवति अतः यथा त्वया बाल्यकाले रचितं तदेव श्रावयतु प्रत्ययः इत्यस्मिन् सूत्रे अर्थवदपदम् आवश्यकम् यदि अस्मिन् सूत्रे अर्थवदपदं न दीयते तदानीम् अनर्थकस्य समुदायस्य प्रातिपदिकसंज्ञापत्ति दश दाडिमानि षड्पूपाः कुण्डमजाजिनं पललपिण्डा अधरो रुकमे तत्कुमार्याः ऐश्वर्यः कितस्य पिता प्रतिसीना इति पुनरेकवारं वाक्यं दश दाडिमानि षड्पूपा दाडिमानि सम्पूर्णम् एकं वाक्यमस्ति षड्पूपाः कुण्डमजाजिनं पललपिण्डा अधरो रुकमे तत्कुमार्या ऐश्वर्यः कितस्य पिता प्रतिसीना इति अयं घटिता तत्र आपत्ति प्रदर्शिता यतोहि अनर्थकस्य समुदायस्य प्रातिपदिकसंज्ञा न स्यात् तदर्थम् अस्मिन् सूत्रे अर्थवत्पदम् आवश्यकम् तथापि अस्य सूत्रस्य अर्थोऽपि उक्ताः अतः सा किं वदति इदानीं मध्याह्ने वक्तव्यं सा यथा यथा शोधनं तथा अन्यथैव गच्छति गीता भवति अन्यथैव गच्छति अधिकम् अतः आगच्छति किं करणीयम् अस्ति अर्थवत्पदम् आवश्यकम् आगतः परन्तु अयभो अर्थवद पदाभावे प्रातिपदिकसंज्ञा आपत्ति नास्ति कथं नास्ति प्रातिपदिकसंज्ञापत्ति अहं ब्रवीमि उत्तरसूत्रं वर्तते कृत्तद्धितसमासाश्च इत्यस्मिन् सूत्रे समासग्रहणं किम् अस्ति नियमार्थकम् अस्ति अस्य अस्य नियमस्वरूपस्य अस्य यत्र नियमस्वरूपं भट्टोजीदीक्षितेन सिद्धान्तकौमुद्यां लिखिता यत्र संघाते पूर्वभागापदं तस्य प्रातिपदिकसंज्ञा चेत् तर्हि समासस्यैव दशदाडिमानि षड्पूपाः कुण्डमजाजिनं पललपिण्डा अधरो रुकमे तत्कुमार्या ऐश्वर्या कृतस्य पितः प्रतिसीना इति अयं समुदाय अयं च संघातो नाम समुदाय तत्र पूर्वभागा षड् तस्य प्रातिपदिकसंज्ञा चेत् तर्हि समासस्यैव अयन्तुनः समासा इदं च वाक्यं तद् समासग्रहणं कृतनियमेनैव अर्थवत्पदं प्रातिपदिकसंज्ञापत्ति नास्ति पुनः
अभावावेपि प्रातिपदिकसंज्ञापत्ति नास्ति। पुनः किमर्थम् अस्मिन् सूत्रे अर्थवद् पुनः अर्थवत् पदाभावे तर्हि नियमः कथं? तदतु यत्र संघाते फलं नास्ति इति वक्तव्यम्। किम्? अर्थवत् ग्रहणं नास्ति तदा तर्हि फलं तर्हि नियमकारः तत्तु कथं? आक्षेपः इदानीं तु कथयति इदानीं नास्ति। फलं नास्ति इति हा, तदेव। हा। तत्र फलं नास्ति। पुनः अर्थवत् ग्रहणं नास्ति। अस्मिन् सूत्रे फलं नास्ति। पुनः किमर्थम् अस्मिन् सूत्रे अर्थवद् ग्रहणम् फलं फलम् अस्मिन् अर्थवद् पदं देयं तर्हि अर्थवद् पदाभावे अत्र दोषः नास्ति। षड् रूपः अस्य स्थलेषु तत् अत्र दोषः नास्ति। पुनः किमर्थम् अस्मिन् सूत्रे अर्थवद् पदं दत्तम् इति भगवतः पाणिनिना अत्र जिज्ञास्यते यदि अस्मिन् सूत्रे अर्थवद् पदं न दीयते तदानीम् अस्य सूत्रस्य सूत्रार्थः भविष्यति। चिन्ता इदानीं किं जिज्ञासति? यदि अस्मिन् सूत्रे अर्थवद् पदं न दीयते तर्हि अस्मिन् एतेषां पञ्चनखानां भक्षणं कर्तव्यं तदतिरिक्तानां न कर्तव्यम् इति एतेषां न केचित् दोषः नास्ति। एतेषां कर्तव्यमेव इति नियमः नियमोऽपि नास्ति। संख्या अस्ति। अतिरिक्तां तु कर्तव्यमेव नैव। एतेषां कर्तव्यं चेत् करोतु, चिन्ता नास्ति। अतिरिक्तानां न कर्तव्यं। न क्रियते चेत् दोषः नास्ति। नियमे तु दोषः, परिसंख्यायां दोषः नास्ति। विजातीयं यथा अयं न गच्छेत् इदं विजातीयं गच्छेत्। अर्थवतां समुदायः अत्र अर्थवत् समुदायः द्विविधः विग्रहः भवति। अर्थवतां समुदायः अर्थवान् चासौ समुदायः। अर्थवतां समुदायः दशदाडिमान् षड्पूपाः कुण्डं जाजिनं पललपिण्डाधरोरुक्मेतत् कुमार्याः स्फयघटस्य पिता प्रतिशीना इति स्वयमेव अर्थवान् नास्ति। अतः नियमः किं व्यावर्तयति? अर्थवत् सजातीयं व्यावर्तयति न तु विजातीयम्। अर्थवान् नास्ति इति किमर्थं नास्ति? समुदायः अर्थवान् यदा अन्वयाभावः पूर्वं किम् उक्तमस्ति? समुदाये किं? समुदाये न प्रतिपादितमस्ति। समुदाये किं भवति? समुदाय
समुदाये आगतानां पदानां या अर्थः तस्य यदा परस्परान्वयः तदा समुदायार्थः इदानीं परस्पर पदार्थानामन्वयः अस्ति नास्ति अन्वयः तर्हि अर्थवान् वान् अर्थकोऽयं समुदायः इदं समुदायः अन्यत् किमपि न आकांक्षा विरहात् अनर्थकः परस्परान्वयित्वा परस्पर किमुचितमन्वयो पदार्थानां नास्ति यत्र कुतानान्वयति भवति समुदायार्थः अनेन अन्यथा उक्तं वा अन्यथा उक्तं वा कुति पदार्थान्वयः कुतः न भवति यतो हि आकांक्षा हाँ अग्रे वक्तव्यं परन्तु अनेन यदि उक्तं तत् अन्यथा तु न उक्तमस्ति अहं कृतवान् अन्यथा तु न उक्तमस्ति तदेव अहं पृच्छामि तत्तु आकाङ्क्षा एव अन्वयः भवति तद् भवतीरपि सम्यक् उच्यते तदनेन यदि उक्तं तत् साधु एव परन्तु तत्र यदि अस्ति सन्ति वा क्रियाणाम् अध्याहारः क्रियते तर्हि 10 दाडिमानि सन्ति तर्हि एकं वाक्यं भविष्यति सन्ति एकं वाक्यं भविष्यति वाक्यस्य एकमेव वाक्यम् अस्ति इदानीं 10 वाक्यानि भविष्यन्ति अवश्यं परन्तु एक तिङ् विशेषकं वाक्यम् इति उच्यते अस्माभिः तेन देखो कः इदानीं सम्पादय चिन्ता यानि नास्ति 10 दाडिमानि षड्भूपा इति एकं वाक्यं भवदुक्तरीत्या 10 वाक्यानि सन्ति भाष्यकृतौ अर्थवत् सजातीयं व्यावर्त्यति न तु विजातीयम् स्थापयतु न करोतु तत्र यथा 10 दाडिमानि षडपूपाः इति समग्रं वाक्यमस्ति तत्र तत्र अन्तिमे समग्रं वाक्यं पूर्वं श्रावयतु यथा अनेन श्रावितं तदनन्तरम् अन्वयं सम्पादयतु भिन्नं भिन्नं वाक्यं बोधयतु स्मरामि वाक्यं तथापि 10 दाडिमानि तत्र अन्तिमे काचन एकां क्रियाम् आश्रित्य समेषामपि प्रकारतया तत्र अन्वयः इदानीं भाष्यकारः अधिकमयं जानाति अधिकं न जानामि तथापि भाष्यकारेण किं तात्पर्येण उक्तमस्ति इति ज्ञातुम् इच्छामि तदेव अस्ति इदानीं नास्ति अन्वयेन कृता अस्ति एकस्यां क्रियायाम् अवयव ज्ञायते परन्तु बुद्धिवैषद्यार्थं प्रष्टुं न शक्नोमि वा वदतु न चिन्ता कास्ति अत्र एकविशेषिका काचन काञ्चन क्रियाम् आश्रित्य समेषां पदार्थानां तत्र अन्वयम् आश्रित्य तर्हि तादृशी का क्रिया अस्ति न स्यात् एका क्रिया का अस्ति तादृशी सत्तात्मिका क्रिया इदानीम् अन्वयं करोतु कथम् अस्त्येव नैव कथं भविष्यति 10 दाडिमानि इदानीं बहूनां अस्ति वाक्ये यत् तदा किं पृथक् पृथक् कुत्रापि अनर्थकता नास्ति कुत्रापि अनर्थकता नास्ति इदानीम् अनर्थकता एव न स्यात् कुत्रापि अस्ति अनर्थकः कथं नास्ति कुत्र घटपदस्य पटपदार्थे अनर्थकता ओहो तत्रापि अस्ति क्रिया अनर्थकता सर्वे सर्वार्थवाचकाः तत्रापि प्रकारविशेषता क्रियते सर्वे सर्वार्थवाचकाः न भवदुक्तरीत्या किं भवेत् कुत्रापि अनर्थकता न विष्यते कुत्र इदानीम् अर्थोद्ग्रहणमेव व्यर्थं स्यात् भवदुक्तरीत्या तु कुत्रापि न विष्यते अयं यः नियमः अस्ति अर्थवताम् अयं नियमः अर्थवसमुदायस्य नियमः भाष्यकृता उक्तम् अत्र द्विविधः विग्रहः टीकाकृतभिः प्रतिपादितम् अर्थवतां समुदाय अर्थवांश्चापि समुदायः भाष्यकृता नोक्तं किन्तु भाष्यकृता किम् उक्तमस्ति अर्थवद्ग्रहणस्य किं प्रयोजनं 10 दाडिमानि षड्पूपाः इदानीं समाजग्रहणेनैव व्यावृत्तिः भवति भाष्यकृता कथम् अर्थवद्ग्रहणस्य व्यावृत्त्यं प्रदर्शितं तेन अयम् अर्थः आगतः अत्र विग्रहद्वयम् अस्माभिः स्वीक्रियते एवम् अतएव विग्रहद्वय स्वीकारे अत्र किं समाजग्रहणेन भवद्भिः व्यावृत्तिः कर्तुं न शक्यते अतएव अर्थवद्ग्रहणस्य इदमेव फलम् कुत्रापि यथा भवद्भिः उच्यते कुत्रापि अनर्थकता न विष्यति सर्वे सर्वार्थवाचकाः तर्हि सर्वे सर्वार्थवाचकाः इति नाङ्गीक्रियते वा न नाङ्गीक्रियते वो सर्वे सर्वार्थवाचकाः नाङ्गीक्रियते नाङ्गीक्रियते तत्रैव इदानीं बहुगण यथा यदि स्यात् चेत् तर्हि इदानीं शिवप्रसादुक्तेन बद्रीविशालस्य बहुधा कथं न विचारः दृश्यते सर्वे सर्वार्थवाचकाः अतः इदं सतिगमके सति तात्पर्ये तत्सर्वमेव आगच्छति बहु योजनीयं भवति सर्वे सर्वार्थवाचकाः इदम् आश्रित्य एव तु लक्षणायाः खण्डनं क्रियते न लक्षणावृत्तिः नाङ्गीक्रियते लक्ष्यार्थस्यापि वाच्यार्थतया तत् सर्वे सर्वार्थवाचकाः तात्पर्ये सति एवं तात्पर्ये सति वक्तव्यमस्ति तर्हि लक्षणा नास्ति चिन्ता कास्ति इदानीं किमस्ति भो तत्र तत्रापि अप्रसिद्धशब्देरूपेण उक्तमस्ति स्वं रूपं शब्दस्य शब्दसंज्ञा इति सूत्रभाष्ये रूपग्रहणस्य किं प्रयोजनम् अर्थवद्ग्रहणे नानर्थकस्य ग्रहणं तत्र द्विविधः अर्थः लोके दृश्यते पदार्थ नाम शब्दविशेषणं भाष्यमस्ति शब्दविशेषण भाष्य यदि कश्चन भाष्यवचनं वदति तत्र किमपि न वक्तव्यम् अहं कथयामि भाष्य कि प्रसिद्धम् अप्रसिद्धं किमपि न वक्तव्यम् अत्र भाष्य अनुसारेण भवितव्यं पूर्वं श्रोतव्यं तदनन्तरं वक्तव्यम् एवं यतोहि कस्यचित् वचनमस्ति वचने किमपि न अन्यथा करणीयमस्ति न कापि तत्र कल्पना करणीया अस्ति वचनं तु वचनमेव
भाष्यकारस्य वचनं तु भेदवदेव अस्ति अस्माकं कृते। रूपग्रहणस्य प्रयोजनं किमस्ति? अर्थवद्ग्रहणे नानर्थकस्य ग्रहणं। तत्र महान् विचारः वर्तते। तत्र नागेशभट्टैः, इदानीं नागेशभट्टस्य इदं वचनमस्ति, सर्वे सर्वार्थवाचिकाः परं लघुमञ्जूषायां लघुमञ्जूषायां रक्षणावृत्ति विनापि गंगायां घोष इत्यादौ तट अर्थस्य लाभः भवति। भाष्ये कृतमस्ति न सम्भवः सर्वे सर्वार्थवाचिकाः। सर्वे सर्वार्थवाचिकाः वर्तते, किन्तु लक्षणानाङ्गीकरणीया इति नागेशेन उक्तम्। इदानीं तत्रैव अस्य किं तात्पर्यं नागेशः किं विवृणोति? तत्रैव द्विविधः अर्थः लोके प्रसिद्धः। कथम्? इदानीं गाम् आन इत्युक्ते यदा इति शब्दस्य प्रयोगः न क्रियते तर्हि गोपदस्य यः प्रसिद्धः शब्दः नाम गोपदेन अर्थस्य बोधः। तर्हि लोके शब्दः शब्दपरः अर्थपरः, शास्त्रे शब्दः शब्दपरः इति रीत्या शब्दविशेषणकम् अर्थविशेष्यकम् इति एकः बोधः। यदा तु इति शब्दः प्रयुज्यते तदा वैपरीत्येन अर्थविशेषणकं शब्दविशेष्यकम् इति आगच्छति। तत्र नागेशेन किम् उक्तं? पदार्थे यत्र अर्थविशेषणता शब्दविशेषता वा भवेत्, शब्दविशेषता अर्थविशेषणता वा भवेत्, उभयत्रापि अस्याः परिभाषायाः तत्र सञ्चारः करणीयः। किन्तु क्वचित् यदि एकस्यैव शब्दस्य सर्वार्थवादिकत्वम् अस्ति तत्तु अस्मद् वैयाकरणानां तथा नास्ति। ये योगिनः सन्ति तेषां कृते सः अर्थः, अयं नियमः। अतएव इयं ब्रह्मरूपकथावत् इति मया पृष्टमपि आसीत् गुरुवे, कथं ब्रह्मरूपकथावत् इत्यस्य किं तात्पर्यं? यथा यः अद्वैत वेदान्तिभिः किं क्रियते? प्रपञ्चस्य नाम ब्रह्म एव सत्यमस्ति, असदस्ति, किन्तु अन्यत् यत् सर्वं वर्तते नाम ब्रह्मकथा योगिन् यस्य तत्त्वसाक्षात्कारः सञ्जातः तस्य कृते वर्तते, अन्येषां कृते नास्ति। तद्वत् योगिनां कृते सर्वे सर्वार्थवाचकाः। अत एव स्वयमेव नागेशभट्टः परिभाषेन्दुशेखरे प्रथमे कृत्रिमयोः कृत्रिमे कार्ये सम्प्रत्यय इति परिभाषा विवरणावसरे उभयगतिः भवति इत्यत्र वदति। सामान्य ज्ञानं तु न बोधोपयोगी। तत्र सामान्य ज्ञानेन सामान्य शब्देन बोधः कर्तुं न शक्यते, यतोहि विशिष्ट ज्ञानस्य तु अपेक्षितत्वात्। अतः अत्र वैयाकरण प्रक्रियायां सर्वे सर्वार्थवाचिका इति नाङ्गीकरणीयम्। तत्रापि लिखितं मनुष्यं योगिदृष्टौ एव योगिदृष्टौ। अर्थवत् सजातीयं व्यावर्तति न तु विजातीयम्। नियमेन व्यावर्तिर्न भविष्यति, अतः प्रातिपदिक संज्ञा पत्ति अस्ति। एतत् दोष परिहाराय अस्मिन् सूत्रे अर्थवत् ग्रहणम् आवश्यकम्। तथा च सूत्रस्य अर्थापि विहिता धातुनिष्ठ प्रतियोगिता निरूपित प्रत्ययनिष्ठ प्रतियोगिता निरूपित भेदत्वावच्छिन्ना विशेष्यता तादृश विशेष्यता समानाधिकरण स्वरूप संबंधावच्छिन्ना भेदत्वावच्छिन्ना भेदनिष्ठ प्रकारता निरूपित आश्रयत्वावच्छिन्ना आश्रयनिष्ठा विशेष्यता तादृश विशेष्यता समानाधिकरण अभेद संबंधावच्छिन्ना आश्रयत्वावच्छिन्ना आश्रयनिष्ठ प्रकारता निरूपित अर्थवत्वावच्छिन्ना अर्थवत्निष्ठा विशेषता तादृश विशेषता समानाधिकरण अभेद संबंधावच्छिन्ना अर्थवत्वावच्छिन्ना अर्थवत्निष्ठ प्रकारता निरूपित शब्द स्वरूपत्वावच्छिन्ना शब्द स्वरूपनिष्ठा विशेषता तादृश विशेषता समानाधिकरण अभेद स्वानिष्ठोद्देश्यता निरूपित विधेयता वक्त संबंधावच्छिन्न शब्द स्वरूपत्वावच्छिन्न शब्द स्वरूपनिष्ठ प्रकारता निरूपित प्रातिपदिकत्वावच्छिन्न प्रातिपदिक निष्ठा विशेषता तादृश विशेषता समानाधिकरण अभेद संबंधावच्छिन्न प्रातिपदिकत्वावच्छिन्न प्रातिपदिक निष्ठ प्रकारता निरूपित संज्ञात्वावच्छिन्न संज्ञानिष्ठा विशेषता तादृश विशेषता समानाधिकरण अभेद संबंधावच्छिन्न संज्ञात्वावच्छिन्न संज्ञानिष्ठ प्रकारता निरूपित तिङत कर्तृत्वावच्छिन्न तिङत कर्तृनिष्ठ विशेषता तादृश विशेषता समानाधिकरण वृत्तत्व संबंधावच्छिन्न तिङत कर्तृत्वावच्छिन्न तिङत कर्तृनिष्ठ प्रकारता निरूपित सत्तात्वावच्छिन्न सत्तानिष्ठ विशेषता। अस्य सूत्रस्य शाब्दबोधो जायते। अत्र विधेयमस्ति किमुद्देश्यमस्ति? सूत्रे किं विधेयमस्ति किमुद्देश्यम्? अर्थवत् ग्रहणम् आवश्यकम् अनर्थकसमुदायस्य व्यावृत्तये। तत्त्वावगतम्। इदानीम् अस्माकमस्ति अस्मिन् सूत्रे विधेयं किमस्ति उद्देश्यं किमस्ति? त्वया उक्तमस्ति न स्वनिष्ठोद्देश्यता विधेयतावत्व सम्बन्धावच्छिन्ना या प्रकारता। किन्निष्ठा प्रकारता?
अत्र सूत्रम् उद्देश्यं किमस्ति विधेयं किमस्ति अर्थवत् किमुद्देश्यं किं विधेयं प्रातिपदिक संज्ञा अत्र विधेयम् उद्देश्यं विधेय अर्थवत् शब्दस्वरूपम् इति उद्देश्यम् विधेयम् अत्रापि हुई एक पदार्थगत प्रकारता विशेषतया अभेदः अवच्छेद्यावच्छेदक भावः हाँ तो अयम् अभेदरीत्या एक पदार्थगत एक प्रकारता विशेषतयोः अवच्छेद्यावच्छेदक भावः अभेदो वा इति नियमः तर्हि एतत् क्रमः सम्भवतः अभेदपक्षे स्यात् यतो अवच्छेदोचिते भावे अस्ति ब्रवीमि तत्र यतो तत्र तु केवलं अतएव कथयामि समानाधिकरणं कथितमस्ति इति तृतीयः कल्पः तत्र आगच्छति एकत्र यदा तत्र समानाधिकरणेन अत्र भेदोऽपि न उक्तः न अवच्छेदकोऽपि उक्तः इति कृत्वा अन्तराभासमानयोः प्रकार विशेषतयोः अवच्छेद्यावच्छेदकः गदाधरस्य जागदीश मतमपि अस्ति न गदाधर मते अवच्छेद्यावच्छेदक भावः जागदीश मते अत्र एवमस्ति इदानीं यत्र यथा अस्माकम् एकत्र अत्र चिन्तयामः भेदस्ति भेदे धातुनिष्ठ प्रकारता निरूपिता विशेष्यता अथ च आश्रयनिष्ठ विशेष्यता निरूपिता प्रकारता अत्र भेदे धर्मद्वयम् एका धर्म प्रकारताख्यः अपरः धर्म विशेषताख्यः इदानीं किमस्ति तत्र जागदीशमतेन उच्यते अत्र अभेदः अर्थात यथा घटनिष्ठा अस्माकं घटो अस्ति इत्यत्र घटनिष्ठाया प्रकारता एवं च तत्र का धर्मः एकः घटत्वम् अपराधर्मः पृथक्बुधनात् कारत्वम् अत्र अनयोः मध्ये भेदो वा अभेदो वा तदानीम् उच्यते अभेदः एकत्र वर्तमानयोः धर्मयोः किं भवति अभेदः अतिरिक्तः न कल्पनीयः तद्वत् अत्र किमस्ति जगदीशः एवं वदति एकत्र विशेषतयोः वर्तमानयोः किं भवति अभेदः भवति यतोहि घटनिष्ठाया भेदनिष्ठा इदानीं या प्रकारता वर्तते एवं च विशेषता वर्तते सा भेदात् अतिरिक्ता नास्ति एकः पक्षः विशेषता प्रकारताश्रयात्मिकः इति रीत्या अतिरिक्तः एव नास्ति इति कृत्वा किं करणीयम् अभेदः अपरः कथयति अवच्छेद्यवच्छेदकभावः एकाधिकरणवृत्तधर्मयोः परस्पर अवच्छिद्यवच्छेदकभावो भवति इदं च अधिकरणं वर्तते अस्माकं भेदः तन्निष्ठा का धर्मः वर्तते अस्माकं एका विशेष्यता अपरश्च प्रकारता तर्हि इदानीं किं वक्तव्यं प्रकारतावच्छिन्ना विशेष्यता उतवा विशेषतावच्छिन्ना प्रकारता परस्परवच्छिद्यवच्छेदकभावो अस्ति परस्परं किं सम्बन्धविशिष्ट सम्बन्धवत्वं संबंध विशेष संबंध अस्ति पठितमस्ति संबंध विशिष्ट संबंधवत्वं तत्र कः चत्वारः सम्बन्धः भवतु नाम अपरस्य इदानीम् अस्माभिः न युज्यते विशेषता प्रकारता भिन्ना विशेषता भिन्ना उक्ता एवं च नापि उक्ता प्रकारतावच्छिन्ना विशेषता अपि किमुक्तं प्रकारता समानाधिकरण विशेषता अर्थात् एतदनन्तरम् अयं विचारः अभेदो वा भेदो वा अतः कुत्रचित् ग्रन्थे लिखितम् अत्र समानाधिकरण शब्देनापि वक्तुं वाच्यमस्ति अतः अयं तृतीयः कल्पः इति कृत्वा एकत्र लिखितम् अतः त्रिधा अस्य शाब्द तत्र प्रकारता विशेषतात्रयोः त्रिधा रूपेण अस्माभिः वक्तुं शक्यते प्रकारता भिन्नाया विशेषता प्रकारतावच्छिन्नाया विशेषता उतवा प्रकारता समानाधिकरण या विशेषता तत्रापि अवच्छेदकता प्रकारता विशेषता रूपा भिन्ना वा तत्तु भिन्नम् अयं विषयः भिन्नः इदानीं प्रकारता निष्ठाया अवच्छेदकता तदवच्छेदकता निरूपिता अवच्छेद्यता विशेषता निष्ठा अतः प्रकारतावच्छिन्ना विशेष्यता अतः इदानीं प्रकारतावच्छिन्न विशेष्यता कुत्र वर्तते भेदनिष्ठा कुत्र वर्तते भेदनिष्ठा पुनः तथैव वक्तव्यं प्रकारतावच्छिन्ना विशेषता प्रकारतावच्छिन्ना विशेषता उतवा प्रकारता भिन्ना विशेषता प्रकारता भिन्ना विशेषता उतवा प्रकारता समानाधिकरण विशेषता अपि च तन्मध्ये तदपि अस्ति न अवच्छेद एक एव अन्तिमः यः स एव विशेषः तत्तु भवति यत्रापि कुत्रापि यदा अस्माकं तत्र मुक्तावल्याम् एकं
खंड वाक्यार्थबोधा एकम अखंड वाक्यार्थबोधा अखंड वाक्यार्थबोध स्वयं विशेषभूतः खंडार्थ वाक्यबोधे भिन्नं भिन्नम् आगच्छति तथा जाति एव चिन्ता कास्ति खंडार्थ घट घटत बहु किं तं घटत्व घटनिष्ठ विशेषता निरूपित प्रकारता कुत्र अस्ति घटत्वे तत्र घटो अस्ति अमयो घटो अस्ति तत्रैव प्रकारता घटत्व धर्मे घटे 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 इदानीं कस्य प्रकारता कृत्याश्रयः या विशेषः कर्तृनिष्ठ विशेषता निरूपित प्रकारता घटे घटे तन्निष्ठ प्रकार तद तादृश विशेषता निरूपित प्रकारता घटत्वे घटत्वे एवं अत्र घटे धर्म घटे घटे धर्मद्वयं भवति उक्तं पृथुनाकारत्व रूपं हाँ। किन्तु यदा एवम् उच्यते द्वयोः धर्मयोः नाम पृथुनाकारत्व रूपस्य घटत्वस्य अभेदः तर्हि जात्याकृति व्यक्तेः सूत्रविरोधः यतो इदानीं जाति आकृति एवं व्याख्याने तु तयोः एकमेव तत्र किमस्ति आकृति अयं प्रतिबुधनाकारत्व कुत्र तिष्ठति घटे घटत्वं घटे घटे एवं इदानीं कल्पनीयं घटत्वं जाति अङ्गीकरणीया वा प्रतिबुधनाकारत्वं तत्तु लघुत्वेन घटत्वमेव अङ्गीक्रियते सम्भवति लघौ सम्भवति गुरौ लघौ तदा भावः अदा इदानीं सम्भवति लघौ गुरौ तदा अभावः इति रीत्या अस्ति इदानीं किमस्ति यत् प्रतिबुधनाकारत्वया धर्मः एवं तया घटत्वधर्मः इदानीम् एकत्र वर्तते कुत्र वर्तते घटे एव परन्तु यद् अस्माकं प्रतिबुधनाकारत्वस्य तथा आकारः व्यक्तित्ववत् नास्ति आकृतिपदेन आकृतिः सम्बन्धः जात्याकृतिव्यक्तया तत् सम्बन्धः समवाय एवं च घटत्वं त्रिषु घटपदं सत्यं यथा अस्माकं आकृतिपदेन जाति तत्र तदेव गृह्यते यत् भाष्ये तद् निरतमस्ति आकृतिपदेन सम्बन्धः अतएव घटपदम् इदानीं चिन्तयतु समवायम् एवं च जात्याकृतिव्यक्तया तत्र यदा तत्तु सम्बन्धपरम् सम्बन्धः एव आकृतिः। अत्र किमस्ति यथा अस्माकं जाति वा व्यक्ति वा पदार्थः महाभाष्ये तथा जाति आकृतिपदेन कार्थः उक्तः एकः एकः जाति परन्तु आकारो उक्तः आगापिण्डः उक्तं अत्रापि स्वीक्रियते गौतम प्रभृति गौतम आगच्छति चिन्ता नास्ति परन्तु अत्र किमस्ति आकृतिः सम्बन्धः तस्मिन् अंशे सत्यज्ञानं न कारणं भवति इति आगतं त्वया यदा उच्यते सम्बन्धोऽपि सत्यभास्या भो इदानीं तु आगतः नैव अतः आकृतिः सम्बन्धः आकृतिपदेन सम्बन्धः पदार्थः उच्यते चेत् स तु सत्यभाष्या एव सम्बन्धः आगतः जात्याकृतिव्यक्तयः पदार्थः इति उच्यते चेत् पदार्थान्तर्गतः शक्तिभास्यः समवायः घटघटत्वं स्यात् कः क्लेशः घटपदं घटत्वं सत्यभास्या नास्ति इति वदति नैव तस्मिन् ज्ञाने शक्तिज्ञानं न कारणं शक्तिधिः सहकारिणी शाब्दबोधे यदुक्तं यत्र तत्र अपि च घटः इति कथनेन शाब्दबोधः भवति वा किम् अखण्ड साधु भवति खण्ड साधु घट इति कथनेन शाब्दबोधः घटपदं कुत्र सक्तं तावदेव ब्रवीमि कुत्र पदं घटपदेन शाब्दबोधः न भवति नैव तन्न वच्मि घटपदं कुत्र सक्तं घटत्वे यत्र समवाये इदानीं भवतु आकृतिपदेन सम्बन्धनिर्धारणमस्ति एवं घटत्वं समवाये एवं च व्यक्तौ शाब्दबोधः कीदृशः शाब्दबोधः तत्र आगत्य तत्रैव लिखितमस्ति अन्तिम तत्रापि अस्ति घटमानेत्य घटीया कर्मता है ना शृणोतु कार्यम् इति खण्डवाक्यार्थबोधः द्वयोः पदार्थे अत्र द्वय पदार्थः अस्त्येव न शृणोतु न कथं नैव चिन्ता नास्ति घट इति विशेष्यः पदार्थः घटत्वं तु पदार्थतः अवच्छेदकः तयोः मध्ये कथं इदानीं बोधः सम्भवति तन्न वच्मि भो घटपदं घट इति कथनेन शाब्दबोधः नैव न भवति तन्न वच्मि घटपदं कुत्र सक्तं घटत्वे घट इत्यत्र शाब्दबोधव्यवहारः भवति अपि तर्हि तात्याशास्त्रे लिखितं शब्दात् आगतः शाब्दः इति रीत्या तत्र शाब्दबोधः शब्दप्रयोगः भवति अस्माकं कः तस्तु शाब्दबोधव्यवहारः न भवति तत्र शक्तिधिः सहकारिणी किञ्चित् अवगतं सर्वोक्तम् इदानीं शब्दात् आगतः शब्दपदेन का अर्थः अत्र गृहीतः अस्ति शब्दपदेन का अर्थः अत्र पदं घटमिति पदमेव यतोहि शब्दश्रवणादेव घटत्वविशिष्टः घटबोधः भवति शाब्दबोधः यदि उच्यते तर्हि तु घटपदात्वं मुखादेव आगतः शाब्दबोधः भवति खलु अनेन यथा उक्तम् इदानीं घटशब्दः अयं कथयति घटशब्दात् शाब्दबोधो न जायते पूर्वं ध्यानं देयम् इदानीं त्वयैव व्युत्पत्तिः कृता घटात् आगता बोधः घट शब्दात् पदात् आगता बोधः शाब्दबोधः इदानीं अयं शाब्दबोधः आगतः न वा आगतः तर्हि एकस्मात् पदात् आगतः तदेव वदन् अस्ति गुरुजी
घट शब्दात् घट शब्दे शाब्द व्यवहारः शब्दात् आगतः इति व्युत्पत्त्या क्रियते। न, अतएव- परन्तु सिद्धान्तः नास्ति। इदानीं श्रोतव्यम् सिद्धान्तस्तु एक पदार्थे अपर पदार्थस्य अतएव सम्बन्धः तत्रैव शब्दबोधः। तत्रैव तत्र इदानीं- संसर्गद्वयम् अस्त्येव न घटस्थले। इदानीं श्रोतव्यं किञ्चित् पदार्थतावच्छेदकः भो। इदानीं- भो पदार्थतावच्छेदकतया न पदार्थयोः सम्बन्धः न तु चिन्ता पदार्थतावच्छेदकः नास्ति। पदार्थयोः सम्बन्धः। घटत्वं पदार्थः अस्ति न वा? घटत्वं नास्ति पदार्थतावच्छेदकः अस्ति। भो यदा घटपदं घटे सक्तं तदा पदार्थतावच्छेदकं घट तद् वस्तुतः तद् यदा न घटति। घटत्वम् अस्ति तस्मिन् काले घटत्वं पदार्थः। एवं तत्र सम्बन्धपदेन तादृशः सम्बन्धोऽपि न क्रियते यथा भवति तत्र उक्ते। अहं गुरुजी, किं कथयामि अयं किं वदति घटत्वे प्रकारतावच्छेदकता अस्ति, घटे विशेषता वर्तते, आकृतिपदेन द्वयोः सम्बन्धः, किन्तु तत्र सम्बन्धपदेन तादृशः सम्बन्धः न क्रियते संयोग समवायरूपः। नहीं सत्यं नहीं तदेव समवायः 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 गृह्यते। नाम समवायः। समवायः अस्ति। इदानीं- अस्माकं कः अभिप्रायः? यदा तत्र घटम् आनय घटम् आनय इति विवरणं करोति तत्रैव मुक्तावली अन्तिमे तत्र खण्डशाब्दबोधः अखण्ड पूर्वं श्रोतव्यम् इदानीम् अस्माभिः श्रुतं तदानीं किं कथयति घटपदेन घटत्वर्थः अमपदेन कर्मत्वम् इति खण्डशाब्दबोधः का पंक्ति इति खण्डशाब्दबोधः तर्हि घटपदात् अस्ति इति एतस् उभयोः मेलनेन यः शाब्दबोधः जायते स एव शाब्दबोधः। कीदृशः शाब्दबोधः? तथा अखण्डशाब्दबोधः। इदानीं घटपदात् यः शाब्दबोधः आगतायाः अर्थः तथा घटपदादेव घटम् इति पदात् घट इति पदात् न नैयायिकरीत्या घटमपि पदमस्ति मूर्खः घटः अपि पदम् ततः शाब्दबोधः न भवति घटशब्दात्। अतएव अहं कथयामि भवति खण्डशाब्दबोधः अतएव अहं कथयामि तत्रत्या पङ्क्तिः खण्डशाब्दबोधः अपि न भवति गुरुजी। यत्र मुक्तावल्यां लिखितमस्ति तत्र घटमानय इत्यत्र घटम् इत्यनेन घटीया कर्मता इति खण्डबोधः उक्तमस्ति तत्र गुरुजी। अत्र उद्घाटे चिन्ता नास्ति ग्रन्थः अस्ति अत्र आम्। मोबाइल में अन्तिमे यदा विशिष्टस्य वैशिष्ट्यं भासते इति रीत्या शाब्दबोधः। तत्र अन्तिमे आगच्छति घटत्वम् इति खण्डशाब्दबोधः अम् इति कर्मत्वं शाब्दबोधः तथा मिलेन अखण्डशाब्दबोधः इति तद् विवरणं करोति अन्तिमे अन्तिमे एव गुरुजी। नहीं तत्र नैव एकदम अन्तिमे पारिभाषिकः पदार्थः यत्र सन्ति तत्र शाब्दबोध प्रक्रियायां शाब्दबोध प्रक्रिया अन्तिमे उक्ता अस्ति स्वतन्त्रतया तत्र न उक्तमस्ति तदेव। कुत्र पश्यति तत्र शास्त्रे नहीं प्रकरणे नहीं महोदय अन्तिमे स्वतन्त्रतया ग्रन्थस्य अन्तिमे शाब्दबोध प्रक्रिया गुणखण्डे अस्ति अन्तिमे ग्रन्थस्य अन्तिमे स्वतन्त्रतया लिखितमस्ति शाब्दबोध प्रक्रिया तत्र पश्यतु शाब्दबोध प्रक्रिया तत्रैव लिखितमस्ति सर्वं का खण्डशाब्दबोधः का खण्डशाब्दबोधः इति सर्वं तत्र विवरणं वर्तते। अहं तत्र यत्र विशिष्टस्य वैशिष्ट्यमिति लिखितं किमर्थं तत्र गच्छति पुनः यत्र अहं कथयामि तत्र कथं न पश्यति किरणावली टीका अन्तिमे तस्मिन् नास्ति। तत्र लिखितमस्ति शाब्दबोध प्रक्रिया किमस्ति शाब्दबोध प्रक्रिया तस्याम् एवं विवरणं वर्तते। शाब्दबोध प्रक्रिया वयं न ब्रूमः कि अत्र अखण्ड शाब्दबोध तथा न भवति परन्तु नैयायिकैः तत्र कथ्यते घटः घटमित्यत्र अमर्थः कर्मत्वं तदा सखा कथयति खण्डशाब्दबोधः खण्डशाब्दबोधः। परन्तु गुरुजी एकं शाब्दबोधस्य लक्षणं कृतम् एकपदार्थे अपरपदार्थे भो महोदय वारं वारं वयं किं ब्रूमः अहं न कल्पयामि अवश्यः गुरुजी यत् खण्डशाब्दबोधः भवतु महावाक्य महाशाब्दबोधः उभयत्रापि शाब्दबोधशब्दस्य अनुगतः अस्ति वा तस्य पारिभाषिकम् अस्ति वा किञ्चित् खण्डशाब्दबोधस्य महाशाब्दबोधस्य वा किमपि न कथयामि मम तत्र आग्रहो नास्ति कश्चनपि आग्रहः नास्ति भवदीयः आग्रहः अस्ति परन्तु अहं किं शाब्दबोध प्रक्रिया यत्र वर्तते तत्र एवं लिखितं तदेव अहं वचनं ब्रवीमि स्वकीयम् अहं किमपि न स्वपक्षतः ब्रवीमि अतः किमस्ति तत्र अखण्डशाब्दबोध प्रक्रिया करणाय कथे पूर्वं खण्डशाब्दबोधः अखण्डशाब्दबोधं प्रति कारणं तदानीं तत्र पदार्थस्यापि शाब्दबोधेन पदेन उक्तं किञ्च अस्माकं यदा आगच्छति परिष्कारः तस्य प्रातिपदिकार्थस्य परिष्कारः तदानीं किं कथयति उपस्थितिपदेन कार्थग्राह्य शाब्दबोधः वा
किं तदानीं साधुभूतपदेन का अर्थः गृहीता शक्यार्थः गृहीता एवं नास्ति साधुभूतपदस्य केवलं संसर्गविशिष्टे अर्थे प्रयोगः तत्र तत्र साधुभूतस्य पदार्थे प्रयोगः अस्ति अतः एतावता साधुभूतस्य पदार्थे प्रयोगः साधुभूत शब्दस्य तत्र प्रकरणानुसारेण लेखा करणीयः शब्दात् आगतः शब्दः इति व्युत्पत्तिः। ओ महोदय तत्र शब्द यत्र शब्दात् आगतः सर्वशब्दपदेन शब्द प्रमाणं गृहीतमस्ति वाक्यं गृहीतमस्ति अतः शब्द प्रमाणस्य किं लक्षणम् तदेव शब्दपदे तदेव आगच्छति अस्माकं वर्णः तदनन्तरं पदं तदनन्तरं शब्दः अत्र लिखितमस्ति वदामि तत्र न वक्तव्यमस्ति किं लिखितमस्ति तत्रैव स्यात् अहं किं कथयामि तत्र क्रमः अस्ति वर्णः पदं शब्दः शब्दपदेन सर्वत्र यदा अस्माकं प्रमाणानां निरूपणं भवति तदानीं शब्दपदेन शब्द वाक्यं ग्राह्यं किं ग्राह्यं वाक्यं तदेव कदाचित् घटम् आनय इति वाक्यमस्ति एतस्य वाक्यस्य वाक्यार्थः बोधो जायते ततः प्राक् किं जायते खण्डशाब्दबोधः तदेव खण्डशाब्दबोधप्रक्रियां कथयति घटपदेन या घटार्थः सा खण्डशाब्दबोधः अमपदेन नैयायिकानां मते अमपि पदं तदर्थाय कर्मत्वं तदपि किं कथयति खण्डशाब्दबोधः तदनन्तरम् अनयोर्मध्ये यः क्रियाकारकभाव सम्बन्धः सा अस्माकं घटमाने इत्यत्र घटपदस्य घटो अर्थः द्वितीयाया कर्मत्वम् अर्थः अहं पूर्वज्ञाय धातुः आनेन अर्थः आख्यातस्य कृते अर्थः इत्येवं खण्डसो बोधः द्वितीयः घटकर्मक आनेनानुकूल कृतिमास्त्वम् इति बोधः द्वितीयः बोधः तदेव कथयति तदेव खण्डशाब्दबोधः किमुच्यते खण्डशाब्दबोधः तदेव कथयामः सा यथा अत्येव आग्रहः न करणीयः इदमेव अस्ति इदं नास्ति एवं न वक्तव्यं कदापि यतो ग्रन्थकृतिभिः बहुत्र तत्र तत्र प्रयोगः कृतः वर्तते यथा अन्यत्र किं गच्छामः व्याकरणे आगतम् अहम् एकं वदामि यद्यपि अत्र न वक्तव्यम् एके विद्वांसः मालिभवने आगताः तदनन्तरं तैः सह अहं कुत्रचित् गतः आसं रेल्वे स्टेशन् मध्ये तैः अहं तैः पृष्टः घट इत्यस्मात् बोधः भवति वा तैः वारं नाम कतिवारम् उक्तं घट इति शब्दात् कदापि बोधः न भवति खण्डवाक्यार्थबोधः कदापि न भवति तैः उक्तं सत् इति अस्माकं तद् बहु न्यायदृष्ट्या गुरुजी उक्तं तैः इति अदेव कथयामि सः तौ कृते सा महान् प्रामाणिकः इति न वदामि परन्तु अदेव कथयामि सः तन पृच्छति तेन रेलयाने न तु घटमान इत्यादौ प्रथमं घटीया कर्मता इत्येवं बोधः तदनन्तरं घटकर्मकमानय इत्यादि बोधः कस्मिन् कल्पे न भवति यस्मिन् कल्पे खलेकपोतन्यायेन बोधः भवति तस्मिन् कल्पे अपरस्मिन् कल्पे च घटीया कर्मता इति बोधः अनन्तरं घटकर्मकमानयनम् इति बोधः तर्हि अत्र किम् आगतं तर्हि इदम् आगतं घटम् इत्यनेन खण्डवाक्यार्थबोधः घटीया कर्मता आगतन तथा कुतः आगतं खण्डवाक्यार्थबोधः अदेव तो खण्डवाक्यार्थ द्वयमस्ति गुरुजी अम् घट इति एवं अहं कथयामि भो वारं वारं तो अहं कथयामि नैयायिकानां तु घटमिति पदं वाक्यमेव अस्ति नैयायिकानां घटमिति वाक्यम् अस्माकं मते पदं तच्चिन्ता का अस्ति अतएव तो अस्माकं मते प्रातिपदिकादपि शाब्दबोधः लिखति वा न लिखति तत्र शब्दात् आगतः शब्दः इत्येव व्युत्पत्तिः पुनः अहं किं कथयामि यदा सर्वत्र शाब्दबोधे यत्रापि शाब्दबोधः शब्दस्य तत्र तु वाक्ये एव परन्तु तत्र किं कर्तव्यम् इदानीं यदा शब्दात् इति पदात् आगतः बोधः तात्पर्यमस्ति वाक्यार्थाभिप्रायेण वाक्यार्थ एकदेशोऽपि वाक्यपदेन उच्यते शब्दात् आगतः व्युत्पत्तिः इति तु केवलम् अत्यन्त बालानां कृते तत्र शब्दः सर्वत्रापि व्याकरणेऽपि शब्दपदेन का अर्थः ग्राह्यः वाक्यमेव सर्वत्र शाब्दबोधः वाक्यार्थबोधः संसर्गबोधः इतः सर्वं किमस्ति पर्यायत्वेन गण्यते अतः एवं नास्ति पदात् बोधान शाब्दबोधपदे उच्यते अस्माकं मध्ये तु प्रातिपदिकादपि वैयाकरणानां मध्ये वैयाकरणं तत्र आगतम् उपस्थितिः वा शाब्दबोधः कः अर्थः ग्राह्यः प्रातिपदिकार्थ तदेव च अतः का ग्राह्यार्थः किं लिखितमस्ति शाब्दबोधः ग्रहे लिखितमस्ति अस्माकं कथं न भवति ते कथयन्ति न भवति परन्तु तेषां मते यदा विवरणं कुर्वन्ति एकस्मिन् कल्पे तदा भवति गुरुः परिष्कार दर्पणे अत्र प्रमाणम् अस्ति भवतां मतस्य देवदत्तो गृहं गच्छति अत्र षट् पदानि सन्ति देवदत्त द्वितीयं पदम् अत्र किमर्थं तत्र तु वयं ब्रूमः नैयायिकानां मते सन्ति एव का कथित न सन्ति तेषां किं समेषां मतं नैयायिकानां
तत्तु भवत्येव सक्तं पदमस्ति तेषां मते भो। देवदत्ते एव न तु देवदत्तः देवदत्ते देवदत्त पदेनैव मतलब देवदत्तः अत्रैव पदम् इति तु न केवलं देवदत्त इत्येव सुविना प्रातिपदिकं पदमस्ति एवं विभक्तिरपि पदमस्ति सक्तं पदम् सत्यं इति रीत्या यद्यपि तत्रापि सूत्रं सुबन्तं पदं तैरपि स्वीक्रियते चिन्ता नास्ति। सुविनापि किमर्थं विवरणं करोति भो तत्र अस्माभिः उक्तमेव सर्वं पूर्वमेव उक्तमस्ति तत्र का चिन्ता अस्ति। गुरुः अस्य कृते प्रमाणम् अत्र अस्य कृते न तस्यापि कृते नास्ति उद्बलकं ददाति एव। स उद्बलकं किमर्थं तत्र किं कथयति गुरुः अस्य मते नैयायिकरीत्या भवतः प्रमाणं शिरोधार्यम् अतः अङ्गीकृतं संसर्गबोधै यद्यपि सर्वत्रापि वाक्यार्थबोधो नाम संसर्गबोधः। यदा एकदेशे बहुत्र व्याकरणे अन्यत्रापि यदा साधुप्रक्रियावेलायां कथयन्ति इदानीं खण्डशाब्दबोधः अखण्डशाब्दबोधस्तु संसर्गमूलकः। किञ्च यदि वेदान्तरीत्या विचारं कुर्मः तर्हि निर्विकल्पकबोधापि शाब्दबोधः निर्विकल्पकबोधापि शाब्दबोधः न तत्र संसर्गता तिष्ठति। इति तु सर्वम् अत्यन्त बालानां कृते अतः बालपदम् अज्ञानि परं बालानां कृते तत्र कथयति तत्र अस्माकं तत्त्वमसीति वाक्यात् निर्विकल्पकबोधः तदानीम् उच्यते निर्विकल्पकबोधः भवति कथं तदानीं किमुक्तं शक्तिवादस्य दृष्टान्ततया उक्तं यथा आकाशपदेन निर्विकल्पक शाब्दबोधो जायते तदवत् तत्त्वमसीति वाक्यात् निर्विकल्पक शाब्दबोधो जायते इति कृत्वा सर्वत्र शाब्दबोधे शाब्दबोधत्वावच्छेदकावच्छेदेन संसर्गबोधो भवति इति तु केवलं बालानां कृते। इदमपि तत्त्वमसीति वाक्यम् अत्र दृष्टान्तः का उक्तः आकाश इति चिन्तयतु। नैयायिकरीत्या कथयति आकाशपदः यथा तत्र निर्विकल्पक शाब्दबोधो जायते तथा अत्रापि निर्विकल्पक शाब्दबोधः जायते। तत्र चिन्तयतु कस्मिन् से दृष्टान्तः अत्र तु वाक्यमस्ति तत्तु केवलं पदमेव अस्ति। नैयायिकरीत्या पदमेव अस्ति पदार्थबोधं दृष्टान्तीकृत्य वाक्यार्थबोधं साधयति कः आचार्यः अस्माकं सर्वस्वभूतः मधुसूदन सरस्वती महोदय। अतः कथयति अतः निर्विकल्पकबोधः अतः एवं नास्ति सर्वत्र शाब्दबोधे संसर्गस्य भानं भवति इति तु न। दृष्टान्तः का उक्तः आकाश इति एतावता नैयायिकैरपि पदादपि शाब्दबोधाङ्गीक्रियते। यदि सा रेलयाने उक्तवान् तदानीम् इदं तत्र इदानीं तां पंक्तिं प्रेषयतु कि इदम् एतस्य किं अहं कथयामि तदर्थम् इदं किं कैतौ शक्तिवादे तेषामेव ग्रन्थः न अस्माकं ग्रन्थः स एव दृष्टान्तत्वेन उपस्थापितः। तदनन्तरं तत्त्वमसीति वाक्यात् निर्विकल्पक शाब्दबोधः जायते इति साधितः। अतः अस्मात् किमागतं पदादपि शाब्दबोधः अतः पदार्थेऽपि शाब्दबोधस्य व्यवहारः नैयायिकैरपि कृतः वर्तते। भवतु नाम ते कथयन्ति एकदेशे एवं चिन्तयामः परन्तु दृष्टान्तः कस्मिन् अंशे अस्ति निर्विकल्पकबोधः भवति सापि शाब्दबोधः उच्यते। अग्रे घटत्व विषय घट उपस्थिति सविकल्पकं निर्विकल्पक यानी घटत्व मात्रस्य उपस्थिति निर्विकल्पक तत्तु लिखितमस्ति निष्प्रकार निर्विकल्पक ज्ञानं तत् लिखितं चिन्ता कास्ति कुत्र लिखितमस्ति तरसङ्ग्रहे नास्ति मुक्तावल्यां सर्वमस्ति इदानीं तत्र तु अस्ति तत्रैव निष्प्रकारकं ज्ञानं घटघटत्वं यथेदं किञ्चित् यदि किञ्चित् एकः पक्षः घटतं पृथक् अस्ति एकः पक्षः घटत्वं न निर्विकल्पकम् एकः पक्षः अस्ति यद् किञ्चिदेव निर्विकल्पकम् एकः प्रकारता विशेषता शून्यं यद् ज्ञानं तद् निर्विकल्पकं ज्ञानं कस्मात् जायते घटपदादेव जायते। चिन्तयतु कथय किमर्थमेवं स्वीकर्तव्यम् विशिष्ट बुद्धौ विशेषण ज्ञानं कारणं घटत्व विशिष्ट बुद्धौ घटत्व पृथक्तया अनुपस्थितिः घटत्वस्य पृथक्तया भानम् अपेक्षितं किमर्थं विशिष्ट बोधाय अतः नैयायिकैः निर्विकल्पक बोधाङ्गीक्रियते आवश्यकता नास्ति परन्तु किमर्थं विशिष्ट बोधे यथा तत्र किम् आगच्छति किं तत्र
अपरः दृष्टान्तः इदानीम् आगतः यदा तैः कार्यकारणभावसंरक्षणाय निर्गुणं निष्क्रियं विलक्षणम् एकं क्षणं तिष्ठति तद्वत् अत्रापि विशेषविशेषणभाववैशिष्ट्यबोधाय पूर्वं निर्विकल्पकबोधाङ्गीकरणीयः एतदेव तेषां तात्पर्यम् सम्प्रति इदानीम् अर्थवदधातुरप्रत्ययः प्रातिपदिकम् इत्यस्मिन् अस्य सूत्रस्य यद् उद्देश्यपदम् आसीत् अर्थवत् इति पदं तत्र विचारः प्रायः सम्पन्नः अर्थवत् पदाभावे अनर्थकस्य समुदायस्य प्रातिपदिकसंज्ञापत्तिः अनेन तत् प्रतिपादितं तथा च सूत्रार्थो विविधः धातुत्वावच्छिन्न धातुनिष्ठप्रकारता निरूपित प्रत्ययत्वावच्छिन्न प्रत्ययनिष्ठप्रकारता निरूपित प्रत्ययान्तदादित्वावच्छिन्न प्रत्ययान्तदादिनिष्ठप्रकारता निरूपित भेदत्वावच्छिन्न भेदनिष्ठप्रकारता निरूपित भेदत्वावच्छिन्न भेदनिष्ठा विशेषता तद्विशेषता समानाधिकरण स्वरूप संबंधावच्छिन्न भेदत्वावच्छिन्न भेदनिष्ठप्रकारता निरूपित आश्रयत्वावच्छिन्ना विशेषता तादृश विशेषता समानाधिकरण अभेद संबंधावच्छिन्न आश्रयत्वावच्छिन्न आश्रयनिष्ठप्रकारता निरूपित अर्थवत्वावच्छिन्ना विशेषता तद्विशेषता समानाधिकरण अर्थवत्वावच्छिन्न अर्थवन्निष्ठप्रकारता निरूपित शब्दस्वरूपत्वावच्छिन्ना विशेषता तादृश विशेषता समानाधिकरण स्वनिष्ठोद्देशता निरूपित विधेयतावत्व संबंधावच्छिन्न शब्दस्वरूपत्वावच्छिन्न शब्दस्वरूपनिष्ठप्रकारता निरूपित प्रातिपदिकत्वावच्छिन्ना विशेषता तादृश विशेषता समानाधिकरण अभेद संबंधावच्छिन्न प्रातिपदिकत्वावच्छिन्न प्रातिपदिकनिष्ठप्रकारता निरूपित संज्ञात्वावच्छिन्ना विशेषता तद्विशेषता समानाधिकरण अभेद संबंधावच्छिन्न संज्ञात्वावच्छिन्न संज्ञानिष्ठप्रकारता निरूपित तिङ्गर्थकर्तृत्वावच्छिन्ना विशेषता तादृश विशेषता समानाधिकरण अभेद संबंधावच्छिन्न तिङ्गर्थकर्तृत्वावच्छिन्न तिङ्गर्थकर्तृनिष्ठप्रकारता निरूपित अथ धात्वर्थ सत्तात्वावच्छिन्ना सत्तानिष्ठा विशेषता अयं शाब्दबोधः प्रस्तुतः तथा च सम्प्रति अस्माभिः इदानीम् उच्यते अत्र अर्थवदधातुरप्रत्ययः प्रातिपदिकम् इत्यस्मिन् सूत्रे प्रत्ययपदम् अप्रत्ययपदम् इति किमर्थं दत्तम् अत्र राम शब्दस्य प्रातिपदिक संज्ञा करणीया वर्तते अयं शब्दः धातुभिन्नः वर्तते राम इति शब्दः अर्थवान् अपि वर्तते तर्हि अत्र प्रातिपदिक संज्ञा भवत्येव तर्हि अत्र प्रत्ययपदस्य प्रत्ययपदं किमर्थं दत्तं तस्य प्रत्ययपदस्य किं फलम् इति मे प्रश्नः भवता साधु जिज्ञासितम् अर्थवदधातुरप्रत्ययः प्रातिपदिकम् अस्मिन् सूत्रे अर्थवदित्यत्र विशेषणम् अप्रत्ययः यदि अस्मिन् सूत्रे अप्रत्ययपदं न दीयते तर्हि को दोषः इति भवदीयायाः जिज्ञासायाः आशयः यदि अस्मिन् सूत्रे अप्रत्ययपदं न दीयते तदानीम् अर्थः भविष्यति धातुनिष्ठप्रकारता निरूपित प्रत्यान्तदादिनिष्ठप्रकारता निरूपित भेदत्वावच्छिन्ना विशेषता तद्विशेषता समानाधिकरण स्वरूप संबंधावच्छिन्न भेदत्वावच्छिन्न भेदनिष्ठप्रकारता निरूपित आश्रयत्वावच्छिन्ना विशेषता तद्विशेषता समानाधिकरण भेद संबंधावच्छिन्न आश्रयत्वावच्छिन्न आश्रयनिष्ठप्रकारता निरूपित अर्थवत्वावच्छिन्ना विशेषता तादृशविशेषता समानाधिकरण अभेद संबंधावच्छिन्न अर्थवत्वावच्छिन्न अर्थवदनिष्ठप्रकारता निरूपित शब्दस्वरूपत्वावच्छिन्ना विशेषता तद्विशेषता समानाधिकरण स्वनिष्ठ उद्देश्यता निरूपित विधेयतावत्व संबंधावच्छिन्न शब्दस्वरूपत्वावच्छिन्न शब्दस्वरूपनिष्ठ प्रकारता निरूपित प्रातिपदिकत्वावच्छिन्ना विशेषता तादृश विशेषता समानाधिकरण अभेद संबंधावच्छिन्न प्रातिपदिकत्वावच्छिन्न प्रातिपदिकनिष्ठ प्रकारता निरूपित संज्ञात्वावच्छिन्ना विशेषता तादृश विशेषता समानाधिकरण अभेद संबंधावच्छिन्न संज्ञात्वावच्छिन्न संज्ञानिष्ठ प्रकारता निरूपित तिङ्गर्थकर्तृत्वावच्छिन्ना विशेषता तादृश विशेषता समानाधिकरण अभेद संबंधावच्छिन्न प्रत्यक्ष संबंधावच्छिन्न तिङ्गर्थकर्तृत्वावच्छिन्न तिङ्गर्थकर्तृनिष्ठ प्रकारता निरूपित असदात्रत्वावच्छिन्ना विशेषता तादृश विशेषताशाली शब्दबोधः एतस्मात् सूत्रात् जायते सम्प्रति अप्रत्ययपदाभावे तर्हि इदानीम् उच्यते मनोरमायां लिखति आचार्य भट्टोजी दीक्षिता अप्रत्ययति किं हरिषु करोषि तत्र सुपित्तस्य सुप्सुपोर् यथा न स्यात् अर्थात् अस्य ग्रन्थस्य तात्पर्यं वर्तते यदि अस्मिन् सूत्रे अप्रत्ययपदं न दीयते तदानीं भवति अस्य लक्षणस्य अतिव्याप्ति कुत्र यथा हरिशब्दात् सप्तम्या बहुवचने सुप्रत्यय आगते सति हर्षु इति रूपं भवति हरिषु इति रूपं भवति एवञ्च
क्री धातोः लट् लकारे मध्यम पुरुषे वचने सिप् कृते करोसि इति रूपं भवति। कथं करोसि इति रूपं कथं भवति? क्री धातोः साधयतु करोति कथं वदति? क्री धातोः लट् लकारे करोसि कस्मिन् लकारे? लट् लकारे मध्यम पुरुषे वचने हाँ सिप् कृते सिति करोसि इति रूपं भवति। अतः अस्माकं वयं हर्षु यः समुदायः अत्र किं विकरणं वर्तते? विकरणं किमस्ति अत्र करोसि इत्यत्र? सब विकरणः वर्तते, स्यन् अस्ति, स्ना वर्तते, स्नो अस्ति, किम्? अत्र असापुर तनादिकृभ्यः तद् कस्मिन् गणे अयं धातुः? क्रियादि तनादि किमस्ति कस्मिन् गणे अस्ति? तनादि तनादिकृभ्यः तनादि तनादि तनादिकृभ्यः। यदि तनादि तद् पृथक्तः क्रीग्रहणं किमर्थं भो? तनादिगणे नास्ति तो पृथक्तः क्रीग्रहणमस्ति। तनादि लिखितं किमस्ति? तनादिकृभ्यः अत्र क्री पृथक्तः तनादिगणे नास्ति। हा, इति तु तत्र अस्ति। अत्रैव तु भवादिगणे अस्ति भो। आम् आम् तथा पृथक् सूत्रमस्ति एतत्। अत्र तत् क्रीग्रहणमस्ति। सिद्धान्तकौमुद्याम् अत्रैव आगतमस्ति निरूपणे। तनादि क्री पृथक्तः ग्रहणमस्ति। ऊकेन भवति करोते ऊ अतु सार्धातुः। तत्तु भिन्नमस्ति कथा अत्र केवलं कुत्र गणे पाठः तनादिगणे नास्ति स्यात् तर्हि तनादि अनेनैव लाभे तत् क्रीग्रहणस्य अन्यत् प्रयोजनम् अस्ति। न अन्यत् तदेव पृथक् अस्ति अतएव क्रीग्रहणमस्ति मदीयं तात्पर्यं तनादि प्रकरणे अस्ति तनादिकृभ्यः तर्हि तनादि स्यात् तर्हि तनादिभ्याय उप्रत्ययः स्यात् आम् आम् तर्हि क्रीग्रहणं अतः तनादिगणे पाठः नास्ति नास्ति कस्मिन् गणे अस्ति तर्हि गुरु तत्रैव सूत्रे एव कृभ्यः हाँ धातोः पाठः कुत्र अस्ति इदानीं तत्रैव अस्ति, यत्र इदानीं नियमार्थम् अस्ति वा सत्यम्। इदानीं क्रियः खल्वपि करोति तनादि पाठादेव प्रत्ययसिद्धे करोति रूपादानं नियमार्थम् अन्यत् तनादिकार्यं मा भूत्। अन्यत् कार्यं तनादिकार्यं अतः तनादिगणे अस्ति तनादिगणे एव अस्ति। सम्यक् सम्यक् अस्ति इदानीं नियमार्थः तदेव गणकार्यस्य अनित्यत्वे लिङ्गम् अन्यानि यानि गणकार्याणि तानि न भवन्ति तेन विश्वसेद अविश्वस्तम् इत्यादि सिद्धे सत्य तर्हि इदानीं इदानीं सम्यक् अस्ति सामान्यम् अनित्यत्वं ज्ञापयति वा विशेषतया ज्ञापयति तनादिगण पठितानामेव वा इतरेषामपि इतरेषां ज्ञातं तर्हि अन्यत्र एकः प्रयोगः अस्ति अहं चिन्तयामि गणपाठमनित्यं की परिभाषा विकरणानाम् अनित्यत्वबोधनाय एवमेव सामान्यतया बोधि तदेव चिन्तयामि सामान्यतया लिखितमस्ति वा विशेषतया किमस्ति का पङ्क्तिः तनादि गणकार्यस्य नित्यत्वे लिङ्गम् किं तनादि गणकार्यस्य गणकार्यस्य नित्यत्वे लिङ्गम् सामान्यगणकार्यस्य वा तनादिगणकार्यस्य न सामान्यगणकार्यस्य तर्हि चिन्ता तेन आसीत् इत्यत्र अदादिगणकार्यं सपोल्लुग् न भवति। हाँ एवं सम्यक् तर्हि भुजो अनवने इदं किं करोति भो तं करोति तं विधानं तत्तु अस्ति भुजो अनवने इति अनवने अर्थात् रक्षणातिरिक्तार्थे कस्मिन् पदे वर्तते दुधादिगणे पदे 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 आत्मनेपदे अस्ति। भुजो अन्यत्र अनवने महिं भुनक्ति अन्यत्र महिं भुनक्ति अदेव अनवने इति किं महिं भुनक्ति अतः रक्षणे भुङ्क्ते नहीं रक्षणे भोजने तु आत्मनेपदम् रक्षणे परस्मैपदम् महिं भुनक्ति इत्यस्य महिं भुनक्ति नाम पृथ्वी प्यालनं करोति। हाँ तत्तु तत्र तु चिन्ता नास्ति परस्मैपदम् अन्यत्र आत्मनेपदम् भोजनं भुङ्क्ते भुञ्जीथाः पालयथाः भुजपालनाभ्यवहारार्थे आत्मनेपदम् भुञ्जीथाः आत्मनेपदस्य अस्ति न रूपमिदं भुञ्जीथाः तदेव तर्हि इदानीम् इदम् अस्माकं तत्र आत्मनेपदं तु पालयथा कृतमस्ति विवरणं कृतमस्ति तदेव विवरणं कृतमस्ति तस्य किमपि तत्र एकम् अस्ति टिप्पण्यां किञ्चित् लिखितमस्ति इदानीं न अवबुध्यते हाँ तदानीं इतः प्रकाशितः एकः ग्रन्थः अस्ति अस्माकं कैलासमठात् तत्र तत्र किमपि लिखितमस्ति कथमेवं कृतमस्ति किञ्च अस्माकं
तत्र किमस्ति तत्र चक्षुं इति ग्रहणात् किं आत्मनेपद अनित्यत्वं गित कार्यं गीताम् आश्रित्य यद् आत्मनेपदं तद् अनित्यं। तर्हि अत्र किम् आश्रितः अस्ति? कुत्र? भुज धातुः मूलं किमस्ति? भुज धातुः भुज पालनाव्यवहारयोः भुजेव अस्ति। तर्हि अत्र अस्माकं स्वरनिमित्तकम् अनुदात्तनिमित्तकम् अनुदात्तनिमित्तकम् अनुदात्ते हाँ तर्हि अनुदात्तनिमित्तम् अनित्यम् अतएव गितग्रहणसार्थकम् तदा अनित्यत्वात् आत्मनेपदे भवति परस्मैपदे भविष्यति उभयं भविष्यति। चलो कस्यचित् अस्ति कश्चन आक्षेपः तदर्थं चिन्तयामि तदानीं सा मम पादे ग्रन्थास्ति इदानीं न मिलति अहं तत्र लिखितमस्ति सदा अहं चिन्तयामि इदानीं न स्फुरति बुद्धौ। अस्माकं हरसु यः समुदायः स च समुदायः धातुभिन्नः वर्तते प्रत्यान्तदादिभिन्नः समुदायः नास्ति अतः हर्ष इति समुदायस्य प्रातिपदिकसंज्ञा पत्र नास्ति परन्तु हर्षघटकस्य सुप्रत्ययस्य अतिव्याप्तिः अस्माकम् अयं हर्षघटकः सुप्रत्ययः धातुभिन्नः वर्तते प्रत्यान्तदादिभिन्नः वर्तते एवञ्च बहुत्व रूप अर्थबोधकत्वात् अर्थवान् अपि वर्तते इति कृत्वा धातुभिन्नत्वमपि गतं हरिषु घटकसु इत्यत्र एवञ्च प्रत्यान्तदादिभिन्नत्वमपि आगतम् अर्थवत्त्वमपि वर्तते अतः एतत् सर्वं तत्र लक्षणस्य गमनात् भवति यत्र अतिव्याप्तिः। यदि अत्र कश्चिनीयं चिन्तयति भवेन्नाम प्रातिपदिकसंज्ञा प्रातिपदिकत्वात् विभक्ति समायाति विभक्तेः समूलनपुंसकात् लोपे कृते करो हरिषु इति रूपे नास्ति कश्चन भेदः तदा एवं नासाङ्कनीयमस्ति कुतः इदानीं इदानीं सुप्रत्ययस्य प्रातिपदिकत्वात् प्रातिपदिकसंज्ञा प्रातिपदिक उत्तर विभक्ति समायाति तदानीं सुप्रत्ययापि पदं भविष्यति तदानीं सात् पदाद्यो एकं सूत्रं वर्तते आदेशप्रत्ययो अनेन सूत्रेण प्राप्तस्य मूर्धन्यादेशस्य सात् पदाद्यो अनेन सूत्रेण निषेधः भविष्यति तदानीं हरिषु इति भवति हरिषु इति रूपापत्ति अतः एतस्य दोषस्य परिहाराय भगवता पाणिनिना अप्रत्ययपदं दत्तम् अप्रत्ययपदे दत्ते सति नास्ति अस्य सूत्रस्य अतिव्याप्तिः कुतः यत्र हरिषु इति समुदाय हरिषु घटकः सुप्रत्ययः स च प्रत्ययः वर्तते न तु प्रत्ययभिन्नः अतः धातुभिन्नत्वेपि अर्थवत्त्वेपि प्रत्यान्तदादिभिन्नत्वेपि प्रत्ययभेदाभावः अस्य हरिषु करोषि एतत् घटकस्य सुप्रत्ययस्य सिप्रत्ययस्य प्रातिपदिकसंज्ञापत्तिः अतः तत्परिहाराय अप्रत्ययपदं दत्तम्। गुरुजी सूत्रेषु यत्र पदानि सन्ति तेषां यदा पदकृत्यं प्रस्तूयते तस्मिन् काले अव्याप्ति अतिव्याप्ति इति शब्दः उचितम् भवति वा? किं वक्तव्यम्? अतः तत्र तद्रूपापत्तिः अनापत्तिः तदस्ति परन्तु अतिव्याप्ति अव्याप्ति शब्दानां प्रयोगस्तु यत्र लक्षणं क्रियते तत्र भवति न तावत् एवं नियमः इदानीम् अस्माकं प्रथमान्यके पस्पदान्यके व्याकरणस्य लक्षणं किं वर्तते? व्याकरणस्य लक्षणं किं वर्तते? सूत्रं लक्षणमस्ति न वा? चिन्ता का लक्षणे सा कथयति चेत् चिन्ता नास्ति तस्य यथा चिन्तयति तथैव अहं ब्रवीमि न भाष्यकारेण लक्ष्यलक्षणं व्याकरणं लक्षणं प्रायशः प्रयोगः न कुर्वन्ति जनाः भवद्भिः सर्वं संस्कृतभाषायां दृष्टमस्ति बहुत्र टीकायां लिखितमस्ति एवं कृत्वा अव्याप्ते किं कः तत्र किं कर्तव्यं नाम यथा अस्मिन् सूत्रे लक्षतावच्छेदक समनीयतत्वं लक्षतावच्छेदकं किं तत्र अर्थवत् शब्दस्वरूपत्वम् इति अङ्गीकरणीयं किं लक्ष्यमस्ति वक्तव्यं चिन्ता नास्ति परन्तु तत्र लक्षतावच्छेदकम् अनुगतमेकं न भवति न तावत् भवता अर्थवद्धातुरप्रत्यय प्रातिपदिकम् इत्यस्मिन् सूत्रे अप्रत्ययपदम् आगतं तस्य फलं दत्तम् अप्रत्यय इति किं
हरिषु करोषि अत्र सुप्सिभोर्मा भूत् इति ग्रन्थरीत्या तस्य तात्पर्यम् ईप्सितम्। हरेषु घटक यः सु वर्तते स धातुभिन्ना वर्तते प्रत्यान्तदादिभिन्ना वर्तते अर्थवानपि वर्तते इति कृत्वा अत्र अतिव्याप्ति स्यात्। तदर्थम् अस्मिन् सूत्रे अप्रत्ययपदं देयम् इति कथितं तथा अस्य सूत्रस्य शाब्दबोधः भविष्यति। धातुनिष्ठप्रकारतानुरूपित प्रत्ययनिष्ठप्रकारतानुरूपित प्रत्यान्तदादिनिष्ठप्रकारतानुरूपित भेदत्वावच्छिन्ना विशिष्यता तादृश विशेषता समानाधिकरण स्वरूप संबंधावच्छिन्न भेदत्वावच्छिन्न भेदनिष्ठप्रकारतानुरूपित आश्रयत्वावच्छिन्ना विशेष्यता तादृश विशेषता समानाधिकरण अभेद संबंधावच्छिन्न आश्रयत्वावच्छिन्न आश्रयनिष्ठप्रकारतानुरूपित अर्थवत्वावच्छिन्ना विशेष्यता तादृश विशेषता समानाधिकरण अभेद संबंधावच्छिन्न अर्थवत्वावच्छिन्न अर्थवत्निष्ठप्रकारतानुरूपित शब्द स्वरूपत्वावच्छिन्ना विशेष्यता तादृश विशेषता समानाधिकरण स्वनिष्ठ उद्देशितानुरूपित देयतावत्व संबंधावच्छिन्न शब्द स्वरूपत्वावच्छिन्न शब्द स्वरूपनिष्ठप्रकारतानुरूपित प्रातिपदिकत्वावच्छिन्ना विशेषिता तादृश विशेषता समानाधिकरण अभेद संबंधावच्छिन्न प्रातिपदिकत्वावच्छिन्न प्रातिपदिकनिष्ठप्रकारतानुरूपित संज्ञात्वावच्छिन्ना विशेषिता तादृश विशेषता समानाधिकरण अभेद संबंधावच्छिन्न संज्ञात्वावच्छिन्न संज्ञानिष्ठप्रकारतानुरूपित लिंगार्थकर्तृत्वावच्छिन्ना विशेषिता तादृश विशेषता समानाधिकरण प्रतित्व संबंधावच्छिन्न तिंगर्थकर्तृत्वावच्छिन्न तिंगर्थकर्तृनिष्ठ हाँ खास लोग में इनका बालक दास जी महाराज जी का हम अप्रत्यय पदस्य मतलब कहीं व्यस्त हो गए कहीं धातु प्रत्ययम न धातु प्रत्ययम इति अधातु प्रत्ययम तर्हि अर्थवत् समविव्यवहारेण नपुंसकलिङ्गः अपि आगतः नय अर्थस्य यतो हि समाहारः समुदायः तर्हि तद्रीत्या लिखितुम् अर्हति चिंता का अस्ति मुने ऋषि आपः किमस्ति तत् अत्र लिखितमस्ति अन्यत्र भवति बहु भवति अनेके आगच्छन्ति समाहारः कथम् इदानीं धातुः धातुश्च प्रत्ययश्च इति तयोः समाहारः धातु प्रत्ययम् न धातु इत्यस्य किं तात्पर्यं तयोः समुदायः यतो हि समाहारः किमर्थम् अङ्गीक्रियते यतो हि अर्थवत् इत्यनेन तावत् सामानाधिकरण्यं वक्तव्यम् अपि च नयार्थस्य प्रत्ययसमाहारः को दृष्टः भवति इत्यत्र भवति इत्यत्र धातु प्रत्ययोः समविव्याहारः सूत्रे अस्माभिः उच्यते इदानीं तस्य तात्पर्यम् आगतं इदानीं यदि समाहारः तर्हि समुदायस्य वैशिष्ट्यं तर्हि इदानीं द्वन्द्वमध्ये द्वन्द्वान्ते समुदाय अन्यतरन्वय गुरु यदि तथा किञ्चित् लिखितमस्ति समुदाये अन्वयः एकत्र इत्थं लिखितमपि अस्ति बहु तत्र महाभाष्ये अपि तत्र अस्माकं किमस्ति किं रत्न पादरत्ने अपि अनेके कल्पाः कल्पिताः अतिवाक् एवं सर्वं तत्तु भवत्येव अतिमिति भूषणसारे अपि आगतुं महाभाष्ये अपि अस्ति न्यासमस्ति भास्करेणापि कृतमस्ति यदा समाहारः अस्ति तर्हि पदार्थानां प्राधान्यं तु नास्ति एव समुदायस्य प्राधान्यमस्ति नया यदि समासः क्रियते इदानीं तर्हि तत्रापि समुदायेनैव सह अन्वयः स्यात् इदं चिन्तनीयमस्ति इदानीं यदा समाहारे समाहार घटक प्रत्येकम् अन्विति न वा तत्समीपे विद्यमानं यत् एवम् अत्र समाहारः कुत्र भवति इति नियमः वर्तते तत्र समासे तत्रैव भवति समाहारः यत्र किं प्राणितुल्यसेनाङ्गानामेव अत्र कथं समाहारः परन्तु तद् वैकल्पिकात् न सिद्ध्यति वा तद् नियमः अस्ति भोः प्राणितुल्यसेनाङ्गानामेव समाहारः एकवत् भवति एकवत् न स्यात् इदानीं धातु प्रत्ययरूपं स्यात् इतरेतर स्यात् अतः किञ्चित् किञ्चित् अस्ति इदानीं यदि भवदुक्तरीत्या समाहारः क्रियते एवं करणीयमस्ति इदानीं धातुस्य प्रत्ययस्य धातु प्रत्ययौ पुनः समासः क्रियते लोपे कृते चिन्ता नास्ति समाहारः तु न भवति आदेशः कथयति एकः प्रत्ययश्च प्रत्ययस्य प्रत्ययौ तत्र न्यासकारेण अयं सः भवितुमर्हति किन्तु पुनः प्रत्ययः समाहारः न भविष्यति गुरुजी यतो नियमः अस्ति तर्हि घटपटम् इति भवति न वा घटपटम् इति भवति न वा घटपटौ घटपटम् समाहारेण न भवति
एक उभयमपि विकल्प्यते भो कथं न प्राण तत्र परिभाषा अस्ति न जात्या सर्वद्वन्द्व विभाषा एकवत् भवति हाँ एकवत् न हाँ यः नियमः अस्ति एकवत् भाव विषये नियमः अस्ति समाहार तदेव इदानीं विषये नियमः नास्ति तदेव इदानीं यदि धातु प्रत्ययति रूपं स्यात् तर्हि न इदानीं तर्हि तत्रापि अभावपक्षे गुरुजी घटपटं यथा भवति तथैव सर्वत्रापि विकल्पः नास्ति तत्र सम्यक्तया पठनीयं विभाषा वृक्षमे एकवत् भाव विषये अस्ति आचार्याः विभाषा तर्हि इदानीं विभाषा वृक्षमे इत्यस्य सूत्रे विभाषाग्रहणं किमर्थम् तत्सर्वम् अस्य अहं न स्मरामि यद्यपि परिभाषन्तु तर्हि तदस्ति विभाषाग्रहणं किमर्थं तद्वक्तव्यं यदि न स्मरति चेत् तर्हि स्वीकर्तव्यं न हा यदि नास्ति यदा सपदति स्म अहं तान् स्वीकरोमि स्मारं स्मारं सपदति तेषां वचनमपि सर्वं स्वीकरोमि किञ्चित् अहमपि वक्तुम् इच्छामि स्मारं स्मारं वक्तव्यं ध्यानं वक्तव्यं परन्तु यः नियमः सः एकवद्भाव विषये अस्ति अस्ति अपि च चार्थे द्वन्द्वः इत्यनेन उभयमपि भवति अतएव तु तावत् उभयं भवति उभयं भवति अरे, तत् परिभाषा अस्ति न विभाषा विभाषा परिभाषा विभाषाधिकारे पाठः चार्थे द्वन्द्वः इत्यनेन सिद्धः एकः विभाषाधिकारः अस्ति बहु विभाषा सूत्रमस्ति तस्य अधिकारे पाठयमस्ति सर्वोऽपि द्वन्द्वः विकल्प्यते तदेव विभाषया सर्वोऽपि द्वन्द्वः विकल्प्यते इति परिभाषा अस्ति तत्तु मया पूर्वमेव उक्तं पूर्वमेव उक्तमस्ति किम् अस्ति इदानीमेव भवन्तः न जानन्ति किम् अस्ति भवन्तः न वदन्ति विभाषाग्रहणं किमर्थं तर्हि विभाषा वृक्षमे इति सूत्रे विभाषाग्रहणं तर्हि किमर्थम् अहं न स्मरामि तर्हि किमर्थं मध्ये पतति भवान् यदि भवद्भिः न ज्ञायते तर्हि किमर्थं भाषया एकमत् विकल्प्यते इति वचनमस्ति न वा अस्ति, इति अस्ति। भाषाबलात् यथा घटपटौ घटपटं साधु तदैव धातु प्रत्ययौ धातु प्रत्ययम् उभयमपि साधु यदा उच्यते एकवत् भाव विषये सः नियमः अस्ति तर्हि इदानीं सर्वोऽपि भाषा एकवत् यदि स्यात् हा तर्हि इदानीं तर्हि सूत्रं किमर्थं किं सूत्रम् प्राणितुल्यसेनाङ्गानां एकवत् भाव विषये नियमकः एकवत् भाव विषये एकवत् भाव कुत्र तत्र च भवति एकवत् भाव कस्मिन् भवति इदानीं तत्र एक प्राणितुल्यादि अङ्गानां नित्यमेव एकवत् भावः पर्यायं तत्र आगच्छति वा तत्रैव समारोहः भवति अत्र एकवत् भावः तर्हि समारोहः एव न आगतं वा भवति आगतं वा किं सम्यक् वदति सा आगतं वा सर्वोऽपि द्वन्द्वः कृते भाषया स फलितार्थम् अस्ति भो फलितार्थया सा परिभाषा पठिता वर्तते फलितार्थः कुतः आगच्छति भाषाधिकारे पाठः उपजीव्यात् एव फलितार्थः आगच्छति न तावत् तदेव तु तर्हि भाषाधिकारे उपजीव्यं चार्थे द्वन्द्वः इति सूत्रम् चार्थे द्वन्द्वः नास्ति भो एकवत् भाव प्रकरणात् इयं परिभाषा लब्धा वर्तते अवश्यम् अवश्यं किम् अवश्यं गुरुजी धातु प्रत्ययम् इति न भवितुमर्हति वा कथं भवति तदेव अस्माकं प्रश्नः अरे सर्वो द्वन्द्वो भाषया विकल्प्यते तर्हि विभाषाग्रहणं किमर्थं हा विभाषा वृक्षमे सूत्रे विभाषाग्रहणं किमर्थं परिभाषा एव सिद्धम् अतः पुनः स्मरणं कृत्वा चिन्तयामः इदानीम् अग्रे चलेत् भवतां यदा स्मृतं तदा चिन्तयामः चिन्ता एते नास्ति जानन्ति यद् विस्मरामि तदेव पुनः पुनः स्मारयन्ति सम्यक् अस्ति तर्हि तत्तु भवताम् इति महान्तः उपकारिणः यद् भवान् विस्मरति तत्रैव स्मारयन्ति तत्तु सम्यक् अस्ति अस्माकं ईदृशः कश्चन नास्ति अहं किं करोमि सिद्धान्ते तु तावत् उभयमपि भवति विभाषाग्रहणं किमर्थं भवतु नाम अत्र इदानीं प्रत्ययपदस्य फलम् अनेन दत्तं सम्प्रति अस्मै किं कः प्रश्नः अस्ति कः दोषः कः अतिव्याप्तिः सम्प्रति अप्रत्ययपदस्य सूत्रार्थम् अस्तु अप्रत्ययपदस्य प्रत्यान्तदादि अर्थाकता प्रत्यान्तदादि अर्थाकरणे कृतत्य समासाश्च इत्यस्मिन् सूत्रे समासग्रहणं मान्तेऽपि तथा च कृतत्य समासग्रहणं नियमार्थकं मान्तेऽपि नियमार्थकं मान्तेऽपि सूत्रीयते नियमार्थकम् अस्ति नियमार्थकम् अस्ति तथा च प्रत्यान्त तदादि भिन्नत्वं न दीयते तदानीम् अस्य सूत्रस्य कः दोषः कुत्र अधिव्याप्ति इति मे प्रश्नः कथयति इदानीं प्रत्ययभिन्नस्य अर्थवतः प्राक्पदिकसंज्ञा वक्तव्या प्रत्यान्तदादिभिन्नस्य किमर्थं तद् प्रत्यान्तदादिभिन्नस्य नियमेन व्यावृत्ति हा नियमे कृतते समासाश्च भवतु नाम किमस्ति बहु सम्प्रति अर्थवदधातुरप्रत्ययः प्रातिपदिकम् अस्मिन् सूत्रे समागतं पदम् अप्रत्ययपदम् ताटस्थ्येन भवितव्यं किञ्चित् इदानीम् अहं जानामि भवन्तः सर्वेपि जानन्ति तथापि तत्र किञ्चित् किञ्चित् यथा मध्ये मध्ये भवति तत्र ध्यानं देयमस्ति
भवती किमपि न जिज्ञास्यते न पृच्छति भवान् न पृच्छति यथास्माकं भावेश महोदय किमपि न पृच्छति राम प्रसाद महोदय वर्तते अस्माकं कदाचित् संजीव महोदय पतति सदा न पतति एवं कः अस्ति वेदांती वेदांती तु वेदांती न वेदांती तु निर्विकल्पक बोधास्ति न तत्र सविकल्पक बोधेव नास्ति एकः एतादृशः विकल्पः आगतः सा निर्विकल्पं याति एकेनैव विकल्पेन एकेनैव न कथ्यते एकेनैव यत्नेन वयं पितरोऽपि किम् आगच्छति न आम्राश्च सिक्ता पितरश्च का क्रिया द्वर्थकरी अतः इदम् अयं चिन्तयति एकेनैव उपायेन द्वयोः सन्तुष्टता स्यात् द्वयोः सन्तोषः स्यात् तन्न सम्भवति कदापि भवतु न अस्मिन् सूत्रे समागतं पदम् अप्रत्यय पदम् तस्य यः अपरः अर्थः कृतः प्रत्यान्तदादि स अर्थः इति न चेत् तथा हि सूत्रस्य अर्थापि विहितः धातुनिष्ठ प्रतियोक्तान् रूपित प्रत्यान्तदादिनिष्ठ प्रतियोक्तान् रूपित भेदत्वावच्छिन्ना विशेषता तादृश विशेषता समानाधिकरण इदानीं वक्तुं धातुनिष्ठ प्रतियोगिता निरूपित प्रत्ययनिष्ठ प्रतियोगिता निरूपित प्रत्ययानिष्ठ प्रतियोगिता नास्ति इदानीं केवलं द्वयमेव अस्ति धातुनिष्ठ प्रतियोगिता प्रत्ययानिष्ठ प्रतियोगिता प्रत्ययनिष्ठ प्रतियोगिता निरूपित भेदनिष्ठ प्रकारता निरूपित आश्रयनिष्ठ विशेषता समान प्रकारता निरूपित शब्द स्वरूप निष्ठ विशेषता प्रकारता निरूपित अर्थवत स्वरूप अर्थवत मध्य तक तुम अर्थवत निष्ठ प्रकारता निरूपित शब्द स्वरूप निष्ठ प्रकारता निरूपित निष्ठ प्रकारता निरूपित अतः अत्र हरिषु करोषि अयं समुदायः धातु भिन्ना वर्तते प्रत्यय भिन्ना वर्तते अर्थवानपि वर्तते तथा च अस्य सूत्रस्य अर्थवत् धातु अस्य सूत्रस्य एकसत्यो द्वितीयं नास्ति अत्र अर्थवत् द्वयं नास्ति अत्र अर्थवत् सत्योऽपि धातुभेदे सत्योऽपि प्रत्ययभेदे सत्योऽपि प्रत्यान्तदादि नास्ति अतः अस्मिन् सूत्रे प्रत्यांत पर्युदासः अंगीकरणीयः प्रत्यांत पर्युदासः अंगीक्रियते सति क्रियमाणे सति अस्मिन् सूत्रे प्रत्यांत कृते सति अस्मिन् सूत्रे प्रत्यांत पर्युदासः अंगीक्रियते सति क्रियमाणे सति अत्र नास्ति अतिव्याप्तिः कुत्र कुत्र अतिव्याप्तिरासीत् कुत्र अतिव्याप्तिरासीत् भोः हर्षु करोषि समुदाये वा समुदाय अवयवे समुदाय अवयवे समुदाये कुत्र अयं किमपि अन्यथा समुदाये वा समुदाय अवयवे कुत्र अतिव्याप्तिः अस्ति प्रत्यान्तदादि न दीयते तर्हि समुदाये हरिषु इत्यस्य समुदाये अतिव्याप्ति वा कुत्र तर्हि सूत्रं किमस्ति तर्हि धातु भिन्नम् अर्थात् धातु भिन्नः प्रत्यय भिन्नः तर्हि अयं प्रत्यय भिन्नः अस्ति हरिषु तर्हि अत्र अतिव्याप्तिः अस्ति कुत्र अतिव्याप्तिः अस्ति अतः समुदाये कुत्र दोषः समुदाये अतः धातुं वर्जित्वा प्रत्ययं वर्जित्वा प्रत्यान्तदादि वर्जित्वा अर्थवत् शब्दस्वरूपं प्रातिपदिक संज्ञा स्यात् अतः नास्ति अतिव्याप्ति अतः नास्ति आक्षेपस्य अवसरः सम्पन्नम् अत्र जयतु संस्कृतं जयतु भारतम् जयतु शास्त्रम्